ओम श्री परमात्मने नमः। अथ सप्तपञ्चाशत्तमोऽध्याय। श्रीशुकुवाच। विज्ञातार्थोऽपि गोविन्दो दग्धानाकर्ण्यपाण्डवान् कुन्तीं चाकुल्यकर्णे सह रामो ययौ कुरून् भीष्मं कृपं सपितरं गान्धारीं द्रोणमेव च तुल्यदुःखौ च संगम्य हा कष्टम् इति होचतुः। लब्ध्वैदन्तरं राजन् सतधन्वानमोचतुः अक्रूरकृतवर्माणौ मणिः कस्मान् गृह्यते योऽस्मभ्यं सप्रतिश्रुत्य कन्यारत्नं विगर्य न कृष्णयादान्यसतत्राजित् कस्मात् भ्रातरमन्वियात् एवं भिन्नमतिस्ताभ्यां सत्राजित् तमसत्तमा शयानमवधिलोभात् स पापाक्षीणजीवितः स्त्रीणां विक्रोशमानानां क्रन्दन्तीनामनाथवत् हत्वा पशून् सौनिकवन्मणिमादाय जग्मीवान् सत्यभामा च पितरं हतं वीक्ष्य सुचार्विता वेल्लपत्तात् तातेति हातास्मीति मुह्यति तैलद्रोणामृतं प्रास्य जगाम गजसावयं कृष्णाय विदितार्थाय तप्ताचख्यो विदुर्वदम् तदा कर्णेश्वरो राजन् उत्सृत्य निर्लोकताम् अहो न परमं कष्टम् इत्यस्त्राक्षौ विलेपतुः आगत्य भगवांस्तस्मात् सभार्या साग्रजा पुरं शतधन्वान् मारेभे हन्तुं हर्तुं मणिं गतता सोऽपि कृष्णोद्यमं ज्ञात्वा भीता प्राणपरीप्सया साहाय्ये कृतवर्माणं याचति सा चाब्रवीत् नामीश्वर्योः कुर्यां हेलनं रामकृष्णयोः को नु क्षेमाय कल्पेत तयोर्विजनम् आचरन् कंसानुगोपितो यद्वेषात्याजिता श्रिया जरासन्धा सप्तदश संयोगान् विरधो गता प्रत्याख्यातः स चाक्रूरं पार्ष्णिग्राहमयाचत सोऽप्याह को विरुध्येत विद्वानीश्वरयोर्बलं या इदं लीलया विश्वं सृजत्यवति हन्ति च चेष्टां विश्वसृजो यस्य न विदुर्मोहितया जया या सप्तहायन शैलमुत्पाट्यैकेन पाणिना दधार लीलया बाल उच्छीलीन्द्रमिवार्वका नमस्तस्मै भगवते कृष्णाय अद्भुतकर्मणे अनन्तायादिभूताय कूटस्थायात्मने नमः। प्रत्याख्याता सतेनापि शतधन्वा महामणिं तस्मिन्यस्याश्वमारुह्य शतयोजनगं ययौ गरुणध्वजमारुह्य रथं रामजनार्दनौ अन्वयाता महावेगे रैश्वैराजन् गुरुद्रुमम् मिथिलायामुपवने विसृज्य पतितं हयं पद्भ्यां धावत् सन्त्रस्ता कृष्णो नप्यन्यद्रवदृशा पदातेर्भगवान् तस्य पादातिस्तं मने विना चक्रेण शिरः उत्कृत्य वाससो विवचिनोन्मणिम् अलब्धं मणिरागत्य कृष्णम् आहाग्रजान्तिकं वृथा हता स तु धनुर्मणिस्तत्र न विद्यते तताह बलो नूनं स मणिः शतधन्वना कस्मिंश्चित् पुरुषेण हस्तस्तमन्वेष पुरं व्रज अहं विधेयमिच्छामि द्रष्टुं प्रियतमं मम इत्युक्ता मिथिलां राजन् विवेश यदुनन्दनः तं दृष्ट्वा सा सोत्थाय मैथिला प्रीतमानसा अर्यामास विधिवदरणीयं समरणैः उवास तस्यां कतिचिन् मिथिलायां समाविभो मानिता प्रीतयुक्तेन जनकेन महात्मना ततोऽशिक्षत गदां काले धार्तराष्ट्रासु योधना केशवो द्वारकामेत्य नित्यं केशवो द्वारकामेत्य निधनं शतधन्वनः अप्राप्तिं च मणे प्राह प्रियायाः कृत विभुः ततः सा कारयामास क्रिया
बन्धोर्हतस्य वै साकं श्रुवद्भिर्भगवान् यायासु साम्पारायिकः अक्रूराग्रतवर्मा च श्रुत्वा शतधनुर्वधम् वियूषतुर्भयवित्रस्तो द्वारकाया प्रयोजकौः अक्रूरे प्रोषिते अरिष्टान्यास वै द्वारकौकसाम् शारीरा मानसास्तापा मूर्दैविकभौतिकाः इत्यङ्गोपदिशन्ते के विस्मृत्य प्रागुदाहृतम् मुनिवासनिवासे किं घटेतारिष्टदर्शनं देवे वर्षितकाशीसा स्वल्फलकायागताय वै स्वसुतां गान्धिनीं प्रादा ततोऽवर्षत्स्मकाशिषु तत्सुतस्तत्प्रभावो सावक्रूरो यत्र यत्र देवो विवर्षते तत्र नोपतापा न मारिकाः इति वृद्धवचा श्रुत्वा नैतावदिह कारणम् इति मत्वा समान्नाय प्राह क्रूरं जनार्दन पूजयित्वा विभासैनं कथयित्वा प्रियाः कथा विज्ञाताखिलचित्तज्ञा स्ममाना उवाचः ननु दानपतेनस्तस्त्वदीयास्ते शतधन्वना स्मयन्त कोमळि श्रीमान् विदिता पूर्वमेव न सत्राजितो अनपत्यत्वाद् गृहीणुर्दुहितुः सुताः दायां निनीयापा पिण्डान् विमुच्चरणं च शेषितं तथापि दुर्धरस्त्वन्यस्त्वय्यास्तां सुब्रते मणिः किन्तु मामाग्रजा सम्यक् न प्रत्येत मणिं प्रति दर्शयस्व महाभागबन्धूनां शान्तिमावह अव्युच्छिन्नामखास्ते यद्य वर्तन्ते रुक्मवेदया एवं सामभिरालब्धा स्वफल्कतनयो मणिम् आदाय वाससाच्छन्नं ततौ सूर्यसमप्रभम् अस्ममन्तकं दर्शयित्वा गातिभ्यो व्रजात्मना विमृज्य मणिना भूयस्तस्मै प्रत्यर्पत प्रभु यस्त्वेदद् भगवति सुरस्य विष्णोर्वीर्याढ्यं व्रजिनरं सुमङ्गलं चाख्यानं पठति शृणुयोत्यनुस्मरेद् वा दुष्कीर्तिं दुरितं होययाति शान्तिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे स्मन्तकोपाख्याने सप्तपञ्चाशत्तमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथाष्टापञ्चाशत्तमोऽध्यायः। श्रीशुकुवाच एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमा इन्द्रप्रस्थं गता श्रीमान् युयुधानादिविभिर्वृतः दृष्ट्वा तमागतं पार्थ मुकुन्दम् अखिलेश्वरम् उत्तस्थुर्युगपदं वीरा प्राणामुख्यमिवागतं परिस्वज्याच्युतं वीरा अङ्गसङ्गहतेन सानुरागस्मृतं वक्त्रं वीक्ष्य तस्य मुदं ययुः युधिष्ठिरस्य भीष्मस्य कृत्वा पादाभिवन्दनं फाल्गुनं परिराभ्याथयमाभ्यां चाभिवन्दिता परमासनासीनं कृष्णं निन्दिता नवोढावृता किञ्चिच्छनैरेत्याभ्यवन्दत तथैव सात्यकी पार्थे पूजितस्याभिवन्दिता निःसादासने अन्ये च पूजिता पर्युपासत प्रथां समागत्य कृताभिवादनस्तया तयातिहार्द्यार्दृशा विरम्भिता आपृष्टवांस्तां कुशलं सहस्नुषा प्रतिस्वसारं परिपृष्टबान्धवा तमाह प्रेम वैक्लव्य रुद्ध कंठाश्रुलोचना स्फुरन्ति तान् बहून् क्लेशान् क्लेशापायात्मदर्शनं तदैव कुशलं नो भूतु सनास्थे कृता वयं ज्ञातिना न स्मृता कृष्ण भ्राता मे प्रेषितस्त्वया न तेस्ति सुप्रभ्रान्तिर्विश्वस्य सुहृदात्मना तथा विस्मृतां शश्वत्क्लेशान् हसिरन्ति स्थिता युधिष्ठिरुवाच किं न आचरितं श्रोयं न वेदाहमधीश्वरा योगेश्वराणां दुर्दर्शो यन्नो द्रष्टा कुमेधसाम् इत्यवैवार्षिकान् मासान् राज्ञा सोऽभ्यर्थिता सुखं जनयन्नयनानन्दम् इन्द्रप्रस्थौकसां विभो एकदा रथमारुह्य विजयो वानरध्वजं गाण्डीवं धनुरादाय तूणौ साक्ष्य सायकौ साकं कृष्णेन सन्तो विहर्तुं विपिनं वनं बहुव्यालमृगाकीर्णं प्राविशत परवीरः
तत्रावेद्यक्षरैर्व्याघ्रान् सूकरान् महिषान् रुरून् सर्वान् गवयान् खड्गान् हरिणाक्षसल्लकान् तान् निन्यो किङ्कराराज्ञे मेध्यान् पर्वण्युपागते तृटपरीता परिश्रान्तो बिभत्य सूर्यमुनामगात् तत्रोपस्त्रस्य विशदं पीत्वा वारिमहारथौ कृष्णौ ददृशतु कन्यां चरन्तीं चारुदर्शनां तामासाद्य वरारोहां सुद्विजां रुचिराननां पप्रच्छ प्रेषिता सख्या फाल्गुना प्रमदोत्तमां का त्वं कस्यासि शृणोषि कुतोषि किं चिकीर्षसि मन्ये त्वां पतिमिच्छन्ति सर्वं कथय शोभने कालिन्दी उवाच अहं देवस्य सवितुर्दुहिता पतिमिच्छति विष्णुवरेण्यं वरदं तपापरं स्थिता नान्यं पतिं मृडे वीरं तं मृते श्रीनिकेतनं तुष्यतां मे सा भगवान् मुकुन्दो अनाथ संश्रया कालिन्दीति समाख्याता वसामि यमुनाजले निर्मिते भवने पित्रा यावदच्युतदर्शनं तथावद् गुडाकेशो वासुदेवाय शोभितां रथमारोप्य तद्विद्वान् धर्मराजमुपागतम् यदयुकृष्णा सन्दिष्टा पार्थानां परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा भगवांस्तत्र निवसन् स्वना प्रियचिकीर्षया अग्नये खाण्डवं दातुम् अर्जुनस्यास्य सारथि सोऽग्निस्तुष्टो धनुराधायाक्षवेदान् रथं नृप अर्जुनायाक्षयो तूढौ वर्म चाभेदमस्त्रविमयस्य मोचितो वैने सभां सख्यमुपाहरत् यस्मिन् दुर्योधनस्याजी जलस्थलदृशिभ्रमा स तेन समनुज्ञाता श्रुतभिश्चानुमोदिता आयौ द्वारकां भूया सात्विकी प्रमुखैर्वृता अथोपयेमे कालिन्दीं सुपुण्यवृक्षोर्जिते वितन्वन् परमानन्दं स्वानां परमं मङ्गलं बिन्दानुबिन्दावावन्त्यो दुर्योधनवसानुगौ स्वयंवरे स्वभगिनी कृष्णे सक्तां निषेधतां राजादिदेव्यास्तनया मित्रविन्द्यां पितश्रुषु प्रसैरतवान् कृष्णो राजन् राज्ञां प्रपश्यतां नग्नजिन्नाम कौसल्या आसीद् राजादिधार्मिका तस्य सत्याभवत् कन्या देवी नाग्निजिति नृप न तां शैकुण्डपावोढुं जित्वा सप्तो गोवृषान् तीक्ष्णशृङ्गान् सुदुर्दुरुषान् वीरगन्धासान् कलान् तां स्तुत्वा वृषजिल्लभ्यां भगवान् सात्वतां पति जगाम कौसल्यपुरं सैन्येन महतावृता स कौसलपति प्रीत्या प्रत्युत्थानासनादिभिः अर्हणेनापि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चक्मे रमापतिं भूयादयं मे पतिराशिषोमलः करोति सत्या यदि मे धृतो व्रते यत्पादपङ्कजरजा शिरसा विभर्ति श्रीरब्जजा सगिरिसा सा लोकपालै लीलातनुसकृतसेतुपरीप्सयेषा काले तत्स भगवान् मम केन तुष्येत् अर्चितं पुनरित्याहे नारायण जगत्पते आत्मानन्देन पूर्णस्य कर्माणि किमल्पका श्रीशुकुवाच तमाह भगवान् दृष्टाकृतासनपरिग्रह मेघगम्भीरया वाचा सस्मितं गुरुनन्दन श्रीभगवान् उवाच नरेन्द्रयाञ्चा कविभिर्विर्गरीता राजन्बन्धोर्निजधर्मवर्तिना तथापि याचे तव स्वदेक्षया कन्यां तुदीयां नैशुल्कदा वयं राजोवाच कोऽन्यस्ते अभ्यधिको नाथ कन्यावरीप्सिता गुणैकधाम्नो यस्याङ्गे श्रीवरसत्यनपायिनी किं त्वस्माभिः कृता पूर्वं समया सात्वतर्षभ पुंसां वीर्यपरीक्षार्थं कन्यावरीपरीप्सया सप्तैते गोवृषाभिर्दुर्दान्ता दुर्वग्रहा एतैर्भग्ना शुभवो भिन्नगात्रा नृपात्मजाः यदि मे निगृहीता स्युस्त्वयैव यदुनन्दन वरो भावान् विमतो दुहितुर्मे श्रियः पते एवं समयमाकर्ण्य बद्ध्वा परिकरं प्रभु आत्मानं सप्तधा कृत्वा निगृह्णालीयैव तान् बद्ध्वा तान् धामभिः सौरभिर्भग्नदर्भान् हतौजसा व्यकर्षलीलया बद्धान् बालोदारुमयान् यथा तथा प्रीता सुष्टां राजा ददौ कृष्णाय विस्मिता
तां प्रत्यगृह्णान् भगवान् विधिवत् सदृशीं प्रभु। राजपत्नस्य दुहितं कृष्णं लब्ध्वा प्रियं पतिं लेभिरे परमानन्दं जातस्य परमोत्सवा। शङ्खभैर्यानगाने दुर्गीतवाद्यद्विजाशिषा नरा नार्या प्रमुदिता शुभा शस्त्रसलङ्कृताः। दशधेनुसहस्राणि पारिवर्यमदाद्विभो यवतीनां त्रिसहस्रां निष्कग्रीवसुवाससाम्। नवनागसहस्राणि नागाक्षतगुणान् रथान् रथाक्षतगुणान् स्वान् स्वाक्षतगुणान् नरान्। दंपति रथमारोप्य महत्या सेनयावृतो स्नेहप्लग्निन् हृदयो यापयामास कौसलास्त्वयितद्रुरूपानयन्तं पतिकन्यकां भग्नवीर्यासु दुर्मर्षायि यदुभिर्गोर्वृषैः पुराः। तान् शताशरव्रतान् बन्धुप्रिय कृतर्जुनः गाण्डीवी कालयामास सिंहाक्षुद्रं मृगानिव। पारिवर्यमुपागृह्य द्वारकामेतु सत्यया रेमे यदुना वृषभोर्भगवान् देवकीसुता। श्रुतकीर्ते सुतां भद्राम् उपयेमे पितृस्वसु कैकेयीं भ्रातृभिर्दत्तां कृष्णा सन्तर्दनादिभिः। सुतां च मद्राधिपतिर्लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैक सुपर्णा सुधामिव। अन्यास्यैवं विधं विधा भार्या कृष्णस्यासन सहस्रशा भवं हत्वा तन्निरोधादाहृताश्चारुदर्शनाः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिषद्वाहो नाम अष्टपञ्चाशत्तमोऽध्यायः। बोले वृंदावन बिहारी लाल की जय। अथैकोनषष्टितमोऽध्यायः। राजोवाच यथा तो भगवतो भौमेन चाहता स्त्रिया निरुद्धा एतदा चक्ष्विक्रमं सांग्रधन्वनः। श्रीशुकुवाच इन्द्रेण हृतक्षत्रेण हृतकुण्डलबन्धुना हृतामराद्रिस्थानेन ज्ञापितो भौमचेष्टितं सभार्यो गरुणारूढा। प्राग्ज्योतिष्पुरं ययो गिरिर्दुर्गे शस्त्रे दुर्गैर्जलान्यनिलदुर्गमं मुरं पाशायुतरिघोरे दृढैः सर्वथावृतं गदया निर्विभेदाद्रीन् शस्त्रदुर्गाणि सायकैः। चक्रेणाग्निं जलं वायुमुरसा पाशंस्तथासिना शङ्खनादेन यन्त्राणि हृदयानि मनस्विनाम्। प्राकारं गदया गुरुवा निर्विभेद गदाधरा पाञ्चजन्यध्वनिं श्रुत्वा युगान्तासनिभीषणं। मुराशयानुतस्थौ दैत्या पञ्चशिराजलात् त्रिशूलमुद्यम सुदुर्निरीक्षणो युगान्तसूर्यानलरोचिरुर्वणाग्रसंस्त्रिलोकीमिव पञ्चभिर्मुखैः। रव्यद्रवत्ताक्षसुतं यथोरगा आविद्यशूलं तरसा गरुत्मते निरस्य भक्तैर्विनयत् स पञ्चभिः। सारोदिशि सर्वदिशोऽन्तरं महा नापूरयन्नण्डकटाहमामृणोदुरत्तदा पतत वै त्रिशिखं गरुत्मतैः। हरिशराभ्याम् अभिनत्रिधौजसा मुखे स्तुतं चापि शरैर्ताडयत्। तस्मै गदां सोऽपिरुषां मुञ्चत् तमापतन्तीं गदया गदामृधे। गदाग्रजो निर्विविधे सहस्रधा उदम्य बाहूनभिधावतो जिता। शिरांसि चक्रेण जहार लीलया विशस्सु पपातां वशीकृत शीर्षो निकृत्तशृङ्गोद्रीरिवेन्द्रतेजसा। तस्यात्मजा सप्तपितुर्वधातुरा प्रतिक्रियामर्षजुषा समुद्यताः। ताम्रोऽन्तरिक्षाश्रमणो विभावसु वसुर्नभस्वानुढस्सु सप्तमा पीठं पुरस्कृत्य च मूपतिं हृदे भौमप्रयुक्ता निर्गन्धृतायुधा। प्रायुञ्जता साध्यशरानसीन् गदा शक्रदृष्टिशूल्यानि जितेरुषोल्बणाः। तच्छत्रकूटं भगवान् स्वमार्गणैः
अमोघवीर्यस्तिलसस्य कर्तः तान् पीठमुख्याननयदयमक्षयं विकृत्य शीर्षोर्भुजाङ्घ्रिवर्मणा स्वानीकपानाच्युतचक्रसायकैस्तथा निरस्ता नरकोदरा सुता निरीक्ष्य दुर्मर्षणा श्रवन्मदैर्गजैपयोधिप्रभवै निराक्रमदृष्ट्वा सभार्यं गरुडोपरि सूर्योपरिष्टात् सत्तडिद्गनं यथा कृष्णं स तस्मै व्यसृजक्षतग्निं योधास्य सर्वे युगपतस्म विव्यधो तद्भौमसैन्यं भगवान् गदाधरजो विचित्रवाजैर्निशितैशिलीमुखैः निकृत्य बाहुरुशिरोद्रविग्रहं चकारितैर्हेव हताशकुञ्जरम् यानि योधै प्रयुक्तानि शस्त्रास्त्राणि कुरुद्वः हरिस्तान्यच्छिन्नतीक्ष्णे शरीरैकैकशस्त्रिभिः ऊह्यमानं सुपर्णेन पक्षाभ्यां निघ्नता गजान् गरुत्मता हन्यमानास्तुण्डपच्छन्नखैर्गजाः पुरमेवाभिसन्नार्ता नरको युध्यत दृष्ट्वा विद्रावितं सैन्यं गरुणेनार्दितं स्वगं तं भौमा प्राहरच्छक्त्या वज्रा प्रतिहतो यथा नाकम्पतया विद्धो मालाहतैव दीपा शूलं भौमच्युतं हन्तुं आददे वितथोद्यमा तद्विसर्गात् पूर्वमेव नरकस्य शिरो हरिः अपाहरद गजस्थस्य चक्रेण क्षुरनेमिना सकुण्डलं चारुकिरीटभूषणं बभौ पृथिव्यां पतितं समुज्ज्वलत् हा हेति साधित्यवृषया सुरेश्वरा मालेर्मुकुन्दं विकिरन्ते ईडिरे ततास्य भूकृष्णमुपेतकुण्डले प्रतप्तजाम्बोनदरत्नभास्वरे स वै जयन्त्या वनमालयार्पत् प्राचेत संक्षत्रमथो मामणिम् अस्तौषि तथ विश्वेशं देवी देववरार्चितं प्राञ्जलिप्रणता राजन् भक्तिप्रवणया धिया भूमिर्वाच नमस्ते देवदेवेश शङ्खचक्रगदाधर भक्तेच्छोपातरूपाय परमात्मन् नमोऽस्तु ते नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाग्रहे नमो भगवते तुभ्यं वासुदेवाय विष्णवे पुरुषायादिबीजाय पूर्णबोधाय ते नमः अजाय जनिस्त्रियस्य ब्रह्मणेऽनन्तशक्तये पारावरात्मन् भूतात्मन् परमात्मन् नमोऽस्तु ते त्वं वै सुसृक्षुं रजा उत्कटं प्रभो तमो निरोधाय बिभर्ष संवृता स्थानाय सत्त्वं जगतो जगत्पते कालाप्रधानं पुरुषो भवान् परा अहं पयो ज्योतिरथानिलो नभो मात्राणि देवा मनीन्द्रियाणि कर्ता महानित्यखिलं चराचरम् त्वय्यद्वितीये भगवन्नयं भ्रम तस्यात्मजोऽयं तव पादपङ्कजं भीता प्रपन्नार्तिहरोपसादिता तत्पालयैनं कुरु हस्तपङ्कजं शिरस्समुष्याखिलकल्मषापां श्रीशुकुवाच इति भूम्यार्थितो वागीर्भगवान् भक्तिनम्रया दत्त्वा भयं भौमग्र्यां प्राविशत सकलध्रिवर्त् तत्र राजन्यकन्यानां षट्सहस्राधिकायुतं भौमाहृतानां विक्रम्य राजभ्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवीरविमोहिता मनसा बभ्रिरे अभीष्टं पतिदेवोपसादितं भूयात्पतिरयं मह्यं धाता तदनुमोदताम् इति सर्वा पृथक्कृष्णे भावेन हृदयं ददु ताः प्राहिणोद्वारवतीं सुमृष्टं विरजोऽम्बराः नरयानैर्महाकोशान् रथाश्वान् द्रविणं महत ऐरावतकुलेभांस चतुर्दन्तास्तरस्विनः पाण्डुरास्य चतुष्षष्टि प्रेषयामास केशवा गत्वा सुरेन्द्रभवनं दत्त्वादित्ये च कुण्डले पूजितस्तिन्दसेन्द्रेण सहेन्द्राण च सप्रिया चोदितो भारयोत्पाट्य पारिजातं गरुत्मति आरोपसेन्द्रान् विविधान् निर्जित्योपानयत्पुरं स्थापिता सत्यभामाया ग्रहोद्यानोपशोभना अन्वगुर्भ्रमरा स्वर्गात् तद्गन्धासवलं पटाः
ययाचयानम्य किरीटकूटविपादौ स्पृशन्नच्युतमर्थसाधनं सिद्धार्थ एतेन विगृह्यते मानवसुराणां च तमो दिगाढ्यताम् अहो मुहूर्तम् एकस्मिन्नागारे सुता स्त्रिया यथोपयेमे भगवान् तावद्रूपधरो व्यया गृहे सुता समनापायतक्यर्कीर्णरस्तसाम्यातिशये सुस्थितः रेमे रमाभिर्निजकामसप्लुप्तो यथेतरो गार्यकमेधिकाशरन् इत्थं रमापतिं वाप्यपति स्त्रियस्यता ब्रह्मादयोऽपि न विदुः पदवीं यदीयां भेजुर्मुदा विरतमेदितयानुरागाः सावलोकानवसङ्गमजल्पलज्जाः प्रत्युद्गमासनवरारणपादशौच ताम्बूलभृश्रमणवीजनगन्धमाल्यैः केशप्रसाररसयनस्नपनोपहार्यैः दासिता अभिविभोर्विदधुस्मदास्यम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पारिजातहरणनरकवधो नाम 59तमो अध्यायः। बोलो वृंदावन बिहारी लाल जी की जय। अथ 60तमो अध्यायः। श्रीशुकवाच कर्णिचित् सुखमासीनं स्वतल्पस्थं जगद्गुरुं पतिं पर्यचरद्भयेऽस्मिं व्यजनेन सखीजनैः यस्तल्लीलया विश्वं सृजयत्यत्यवतीश्वरा सहि जाता स्वसेतूनां गोपीताय यदुस्वजा तस्मिन्नन्तर्गृहे व्राजन्मुक्तादाम विलम्बिना विराजिते वितानेन दीपैर्मणिर्मयैरपि मल्लिकादामपि पुष्पैर्द्विरेफकुलनादितैः जालन्धरे प्रविष्टस्य गोपी चन्द्रमसोमलैः पारिजाते वनामोदवायु नोद्यानशालिना धूपैर्गुरुजयराजन् जालरन्ध्र विनिर्गते पयापेन निभे शुभ्रे पर्यङ्के कशिपूत्तमे उपतस्थे सुखासीनं जगतामीश्वरं पतिं बालव्यजनमादाय रक्तदण्डं सखीकरात् तेन विजयति देवी उपासांशक्र ईश्वरं सोपाच्युतं कुणयन्ती मणिनूपुराभ्यां रेजेऽङ्गुलीयवलयव्यजना गृहस्था वस्त्रान्तगूढकुचकुङ्कुमसोडहार भासानितं व्यधृतया चपरार्धकाञ्च्या तां रूपिणीं श्रियमनन्यगतिं निरीक्ष्य या लीलया धृततनोरनुरूपरूपा प्रीता स्मयन्नलककुण्डलनिष्ठकण्ठवक्त्रोल्लसितस्मितसुधां हरिराभभासे। श्रीभगवानुवाच राजपुत्रीप्सिताम्भोः लोकपालविभूतिभिः महानुभाव श्रीमद्भिरूपोदौर्यबलोर्जितैः तान् प्राप्तानर्थितो हित्वा चैत्यादीनीश्वर दुर्मदान् दत्त्वा भ्राता स्वपिता च कस्मान्नो ववृषे स्मान् राजभ्यो बिभ्रता शुभ्रो समुद्रं शरणं गतान् बलवद्भिः कृतद्वेषान् प्रायस्त्यक्त्य नृपासनान् अस्पृष्टवर्तमनां पुंसामलोकपथमीयुषाम् आस्थिता पदवीं शुभ्रं प्रायासीदन्ति योषिता निष्किञ्चना वयं सस्वन् निष्किञ्चन जनप्रिया तस्माद्रायणाढ्या मां भजन्ति सुमध्यमे ययोरात्मसमं विद्यं जन्मैश्वर्याकृतिर्भवा तयोर्वियाहो मैत्रिणा नोत्तमाधमयोपचित् वैदर्भे तद्विज्ञाय त्वया दीर्घसमीक्षया वृता वयं गुणैरीना भिक्षुभिः श्लाघिता मुग्धा अथात्मनोऽनुरूपं वै भजस्व क्षत्रियर्षभम् येन त्वां शिशा सत्या यामुत्र न लप्स्यसे चैत्यसाल्वजरासन्ध दन्तवक्राद्रयो नृपा मम द्विषन्ति मामूरो रुक्मि तत्ता चापि तवाग्रजा तेषां वीर्यं मदान्धानां दृप्तानां स्वयनुत्तये आनीतासि मया भद्रे तेजो अपहरता सताम् उदासीना वयं नूनम् अस्त्र प्रत्यार्थकामुका आप्तलब्ध्या स्महे पूर्णा गेहयो ज्योतिरक्रिया। श्रीशुकुवाच
एतावदुक्त्वा भगवानात्मानं वल्लभामिव मन्यमानां विश्लेषात् तत्पग्न उपारमत। इति त्रिलोकेश पतेस्तदात्मना प्रियस्य देव श्रुतपूर्वमप्रियम् आश्रुत्य भीता हृदि जात वेपतु चिन्ता दुरन्ता रुदति जगामहा। पदा सुजातेन नखारुणश्रिया भुवं लिखन्त्यश्रुभिरञ्जनासितैः आसिञ्चति कुङ्कुमरुषितोस्तनो तस्थावधो मुख्यति दुःखरुद्वाक् तस्यासु दुःखभयशोकविनष्टबुद्धेरस्ताक्षलद्वलत् यतो व्यजनं पपात देहस्य विक्लधिया सा सैव मुह्यन् रम्भेव वायुविहिता प्रविकीर्यगेशान्। तद्दृष्ट्वा भगवान् कृष्णा प्रियायाः प्रेमबन्धनं हास्यप्रौढिं जानन्त्या करुणा सोऽन्वकम्पत। पर्यङ्कादवरुह्यासु तामुत्थाप्य चतुर्भुजा केशान् समूह्य तद्वक्त्रं प्रामृजत पद्मपाणिना प्रमृज्याश्रुकले नेत्रे स्तनौ चोपहतौ शुचा आश्लिष्य बाहुना राजनन्यविषयां सतीं सान्त्वयामास सान्त्वज्ञा कृपणां प्रभु हास्यप्रौढि ब्रह्मचित्तां मदहरां सतां गतिः। श्रीभगवानुवाच मामा वैदर्भसूयेथा जाने त्वां मत्परायणां त्वद्वचा श्रोतुकामेन स्वेल्याचरितमङ्गने मुखं च प्रेम संरभ्य स्फुरिता धर्मीक्षुतं कटाक्षे पारुणापाङ्गं सुन्दर भ्रुकुटीतटम् अयं हि परमो लाभो गृहेषु गृहे मेदिनां यन्नैव नीयते यामः प्रियापि रुहामिनी। श्रीशुकवाच सैवं भगवता राजन् वैदर्भी परिसान्विता ज्ञात्वा तत्परिहासोक्तिं प्रियत्यागभयं जहौ बभासरसभं पुंसां वीक्षन्ति भगवन्मुखं सव्रीडाहासरुचिरस्त्रीग्धा पाङ्गेन भारत। रुक्मिणीवाच नन्वेव मे तदरविन्दविलोचनाः यद् वै भवान् भगवतो असदृशी विभुम्ना क्वा स्वे महिम्न्यभिरतो भगवान् श्रुतिसा क्वा गुणप्रकृतिर्गृहीतपादा सत्यं भयादिगुणेभ्युरुग्रवान्ता सेते समुद्रकुलं वनमात्रात्मा नित्यं कदिन्द्रियगणैकृतविग्रहस्त्वं त्वत्सेवकैर्नृपपदं विदुतं तमोन्नम् त्वत्पादपद्ममकरन्दुजुषा मुनीना वरमास्फुटं नृपसुभिर्ननु दुर्विभाव्यं यस्मादलौकिकमिव हेतेश्वरस्य भूमस्तवेहितमतो अनुये भवन्तम् निष्किञ्चिनो ननुभवान् नयतोऽस्ति किञ्चित् यस्मै बलिं बलिभुजोऽपि हन्त्यजाद्याः न त्वां विदन्त्वसूत्रपोऽन्तकमाढ्यतान्धा प्रेष्ठो भवान् बलिभुजामपि तेऽपि तुभ्यं त्वं वै समस्तपुरुषार्थमयः फलात्मा यद्वाक्षया सुमतयो विसृजन्ति कृतस्नं तेषां विभो समुचितो भवतः समाजा पुंसः स्त्रिया रतयो सुखदुःखिनोर्न त्वं न्यस्तदण्डमुनिभिर्गदितानुभावात्मात्मादस्य जगतामिति मे व्रतोऽसि हित्वा भगवद्भ्रुव उद्वीरितकालवेगस्दुस्ताशिषो अब्जभो भवनाकपतीन् कुतोऽन्ये जाड्यं वचस्तव गदाग्रजयस्तु भूपान् विद्रावसाङ्ग्रनिनदेन जहर्थमास्त्वं सिंहो यथा स्वबलिमीषु पशून् स्वभागं तेभ्यो भयाद् यदुदं शरणं प्रपन्ना यद्वाक्षया नृपशिखामणयो अवोङ्गवैन्ये जायन्त नाहुष गयादयैकपत्यम् राज्यं विसृज्य विविशुर्वनमम्बुजाक्ष सीदन्ति तेन पदवीं तया स्थिता किं कान्यं श्रयेत तव पदसरोजगन्धं माघ्राय सन्मुखरितं जनतापवर्गं लक्ष्मालयं त्वविगणिगुणालयस्य मर्त्या सदोरुभयमर्थविविक्तदृष्टिः तं त्वानुरूपं भजं जगतामधीश
महात्मानमत्रं च परत्र च कामपूरम् स्यान्मे तवाग्रिरणं श्रुतिभिर्भ्रमन्त्यायो वै भवन्त्यम् उपयात्यन्यतापवर्गा तस्य सुरश्च्युतनृपा भवतोऽप्यधिष्ठा स्त्रीणां गृहेषु खरगोशबिडालवृत्त्याः यत्कर्णमूलमरिकर्षणनोपयायादयुष्मत्कथा मृडविरिञ्च सभासु गीता त्वकस्रवस्त्वकसमस्त्रुरोम नखकेशपिनद्धमन्तर्मांसास्थिरक्तक्रमिविट्टकफपित्तवातं जीवक्षवं भजति कान्तमतिर्विमूढा याति पदाब्जमकरन्दमजघृति स्त्री अस्तु त्वम्बुजाक्ष मम ते चरणानुरागात्मन्रतस्य मयि चानतिरिक्तदृष्टे यर्यस्त्ववृद्धसुपात्तरज्योतिमात्रो मामीक्षसे तद्वहन परमानुकम्पा नैवालिकमहं मन्ये वचस्ते मधुसूदन अम्बाया इव हि प्राया कन्याया स्यादरतिः क्वचित् गूढायाश्चापि पुंसल्या मनो अभ्येति नवं नवं बुधोऽसति न बिभ्रयात् तां बिभ्रदुभयच्युता श्रीभगवानुवाच साद्वेतच्छ्रोतु कामस्त्वं राजपुत्री प्रलम्बिता मयोदितं यदन्वाथ्य सर्वं तत् सत्यमेव हि यान् यान् काम्यसे कामान् मय्यकामान् भामिनी सन्ति हेकान्तभक्त्यास्तव कल्याणी नित्यदा उपलब्धं पतिप्रेम पातिव्रत्यं च तेन घे यद्वाक्यशाल्यमानाया न धीर्यमपकर्षिता यो मां भजन्ति दाम्पत्ये तपसा व्रतचर्यया कामात्मानोपवर्गे सम्मोहिता मम मायया मां प्रापमानिन्यमपवर्गसम्पदं वाञ्छन्ति ये सम्पदैव तत्पतिं ते मन्दभाग्या निरेप्ये नृणां मात्रात्मकत्वान्निरयासु सङ्गमः दृष्टाग्रहेश्वर्यसकृन्मयि त्वया कृतानुवृत्तिर्भवमोचनी कलैः सुदुष्करासौ सुतरां दुराशिसो ह्यसुम्भराया निकृतिञ्जसु स्त्रिया न त्वादृशीं प्रणयिनीं गृहिणीं गृहेषु पश्यामि माननीया स्वविवाहकाले प्राप्तान् नृपानवगणय्य रहो हरो मे प्रस्थापितो द्विज उपसृतसत्कथस्य भ्रातुर्विरूपकरणं युधि निर्जितस्य प्रोद्वाह पर्वणि च तद्वदमक्षगोष्ठ्यां दुःखं समुत्थमसौ अस्मदयोगभीत्या नैवाब्रवी किमपि येन तेन वयं जितास्ते दूतस्त्वात्मलभने सुविविक्तमन्त्रा प्रस्थापितो मयि चिरायति शून्यमेतत् मत्वा जिहास इदमनङ्गमन्ययोगं तिष्ठेत तत्त्वति वयं प्रतिनन्दयामा श्रीशुकुवाच एवं सौहृदसंलापैर्भगवान् जगदीश्वरा स्वरतो रमया रेमे नरलोकं विडम्बयन् तथान्यासामपि विभुर्गृहेषु ग्रहवानिवा स्थितो ग्रामे दीयान् धर्मालोकर्गुरुर्हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्ण-रुक्मिणी संवादो नाम षष्ठीतमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ एकषष्टितमोऽध्यायः। श्रीशुकुवाच एकैकशस्ता कृष्णस्य पुत्रान् दशदशाबला अजीजनन् नवमान् पितुः सर्वात्मसम्पदा गृहाद् नपगं वीक्ष्य राजपुत्र्योचितस्थितं प्रेष्ठं न्यमंसत संसं न ततत्त्वविदस्त्रिया चार्वब्जकोशवदनायतबाहुनेत्र सप्रेम
महासरसवीक्षितवल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं सविभ्रमैः समसकनवनिता विभुनः स्मायावलोकलवदर्शितभावहारिर्भूमण्डलप्रहितसौरतमन्त्रसौण्डैः पत्यंसु षोडशसहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितं करणैर्न सेको इत्थं रमापतिमवाप्य पतिस्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयां भेजुर्मुदा विरधमेदितयानुरागाः सावलोक नवसङ्गमलालसाध्यं प्रत्युद्गमासन्नवारारणपादशौच ताम्बूलविश्रमणबीजनगन्धमाल्यैः केशप्रसारशयनस्नपनोपहार्यैर्दास्यस्ता अपि विभोर्विदधुस्मदास्यं तास्यां या दशपुत्राणां कृतस्त्रीणां पुरोधिताः अष्टो महिष्यस्तत्पुत्रान् प्रद्युम्नादीन् गृह्णामि ते चारुदेशनासुदेशनस्य चारुदेहस्य वीर्यवान् सुचारुश्चारुगुप्तस्य भद्रचारुस्तथा परः चारुचन्द्रो विचारुश्च चारुश्च दशमो हरेः प्रद्युम्न प्रमुखा जाता रुक्मिणां नावमां पितुः भानुसुभानु सर्भानु प्रभानुर्भानुमास्तथा चन्द्रभानुर्बृहद्भानुरतिर्भानुस्तथाष्टमा श्रीभानुप्रतिभानुश्च सत्यभामात्मजा दशसाम्बा सुमित्रा पुरजिच्छतजिच्च सहस्रजित् विजयश्चित्रकेतुश्च वसुमाना द्रविड़ा क्रतु जाम्बवन्त्या सुता हेते साम्बाद्या पितृसम्मताः वीरश्चन्द्रो अश्वसेनस्य चित्रगिग्गुरुवेगवान् वृषा आमाशङ्कुर्वशा श्रीमान् कुन्तीर्णार्जिते सुताः श्रुता कविर्वृषो वीरासु बाहुर्भद्र एकलः शान्तिर्दर्शा पूर्णमासा कालिन्द्या सोमको वरा प्रघ्रोषो गात्रवान् छिन्नो बला प्रबलो वृद्वगा मार्दया पुत्रा महाशक्ति सावशुभ पराजिता वृकोर्षो नीलो निगृधो वर्धनोन्नादेव च महाशापाम्नो वह्निर्मित्रविन्दात्मजाक्षुधिः संग्रामजित बृहत्सेन शूरा प्रहरणो वरिजित जया सुभद्रो भद्राया वामयायुष्य सत्यका दीप्तिमांस्तामृतप्ताद्यारोहिण्यास्तनया हरे प्रद्युम्न्याश्चानिरुद्धो भूद्रुक्ममत्या महाबलः पुत्रा तु रुक्मिणो राजन्नाम्ना भोजकटे पुरे एतेषां पुत्रपौत्रास्य बभूव कोटिशो नृप मातरा कृष्णजातानां सहस्राणि च षोडश राजोवाच कथं रुक्मयरिपुत्राय प्रादात दुहितरं युधि कृष्णेन परिभूतस्तं हन्तुं वृन्तं प्रतीक्षते एतदाख्याहि मे विद्वन् दिशो वैर्वाहिकं मिथा अनागतमतीतं च वर्तमानमतीन्द्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः श्रीसुवाच व्रता स्वयंवरे साक्षादनङ्गोऽङ्गयुतस्तया राज्ञा समेता निर्जित्य जहारैकरथो युधि यद्यप्यनुस्मरन् वैरं रुक्मिणी कृष्णावमानिता व्यतरदभागिनेयाय सुतां कुर्वन् सुप्रियं रुक्मिण्या अस्तनयां राजन् कृतवर्मसुतो बलि उपयेमे विशालाक्षीं कन्यां चारुमतीं किल दौहित्रायानिरुद्धाय पौत्रीं रुक्मयदाद्धरे रोचनां बद्धवैरोपि सुप्रियचिकीर्षया जानाद्धर्मं तद्यौनं स्नेहपाशानुबन्धना तस्मिन् अभ्युदये राजन् रुक्मिणी रामकेशवौ पुरुभोजकटं जग्मु साम्ब प्रद्युम्नकादया तस्मिन् निर्विद्य उद्वाह कालिंग प्रमुखान् नृपाः दृप्तास्ते रुक्मिणं प्रोचुर्बलम् अक्षैर्विनिर्जय अनचज्ञो ह्यं राजन्नपि तद्व्यसनं महत् इत्युक्तो बलमाहूय तेनाक्षे रुक्मदीव्यत शतं सहस्रमहितं रामस्तत्राददेपणं तं तु रुक्मय जयत्तत्र कालिङ्गा प्राह सद्बलं दत्तान् सन्दर्शयनुच्चैर्नामृष्यत् तदहलायुधः
ततो लक्ष्यं रुक्मयग्रहादग्लहं तत्राजयद्बलः जित्वानहमित्याह रुक्मिकेतोमाश्रिता मन्युना क्षुभिता श्रीमान् समुद्र इव पर्वणि जात्यारुणाक्षो अतिरुषा निर्बुधं ग्लहमाददे तं चापि जितवान् रामो धर्मेण क्षलमाश्रिता रुक्मी जितं मया त्रयमे वदन्तु प्राश्निकाय तदा ब्रवीन् भो वाणी बलेनैव जितो ग्लहा धर्मतो वचनेनैव रुक्मी वदति वै मृखाः तामनादृत्य वै दर्भो दुष्टराजन्यचोदिता सङ्कर्षणं पर्यसन् बभासे कालचोदितः नैवाक्षुकोविता यूयं गोपालावनगोचरा अक्षैर्दिव्यन्ति राजानो वाणयिष्यन् भवादृशाः रुक्मिणैवमधिक्षिप्तो राजवेशोपहासिता क्रुद्धा परिगमुद्यम्य जग्ने तं निर्मूढ संसदि कलिङ्गराजं तरसा गृहीत्वा दशमे पदे दन्तान् पातयन् क्रुद्धो यो अहसद् बिव्रतैर्द्विजैः अन्ये निर्भिन्नबाहुर्शिरसो रुधिरोक्षिताः राजानो दद्रुर्भीता बलेन परिघादिताः नीते रुक्मिणीश्याले नाब्रवीत् साधु साधु वा रुक्मिणीबलयो राजनस्नेहभयं भयाद्धरी ततो अनिरुद्धं स सूर्यावरं रथं समारोप्य ययुकुशस्थलीं रामादयो भोजकटादसार्यां सिद्धाखिलार्थं मधुसूदनाश्रया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धविवाहे रुक्मिवधो नाम 61तमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ 62तमोऽध्यायः। राजोवाच बाणस्य तनयामुषामुपयेदुत्तमः तत्र युद्धम् अभूत् घोरं हरिशङ्करयोर्महत् एतद् सर्वं महायोगिन समाख्यातं तमर्हसि। श्रीशुकुवाच बाणापुत्र शतज्येष्ठो बलेरासीन्महात्मना येन वामनरूपाय हरे यदाय मेदनी तस्यो रसासुतो बाणास्यो भक्तिरता सदा मान्यो वदान्यो धीमांस सत्यसन्धो दृढव्रता शोणिताख्ये पुरे रम्ये च राज्यमकरोत्पुरा तस्य शम्भुप्रसादेन किङ्करायुते मरा शास्त्रबाहुर्वाद्येन ताण्डेवतो शयन्वृडम् भगवान् सर्वभूतेषु शरण्यो भक्तवत्सलावरेण छन्दयामास समतं बभ्रे पुराधिपं स एकदाहं गिरिशं पार्श्वस्थं वीर्यदुर्मदः किरीटेनार्कवर्णेन संस्पृश्य तत्पदाम्बुजं नमस्ये त्वां महादेव लोकानां गुरुमीश्वरं पुंसां पूर्णकामानां कामपुरावराङ्घ्रिपं 2सहस्रं त्वया दत्तं परं भाराय मे भवत् त्रिलोक्यां प्रतियोद्धारं न लभे त्वद्रते समं कण्डूत्या निवृतैर्दोभिर्युत्सुर्दिग्जानहम् आद्यायां शृण्वन्त्रीनभीतास्तेऽपि प्रदुद्रुवुः तच्छ्रुत्वा भगवान् कृतं केतुस्तु भज्यते यदा त्वद्दर्पघ्नं भवेन्मूढं संयुगं मत्समेन ते युत्युक्ता कुमतिर्हृष्टा स्वगृहं प्राविशन्नृप प्रतीक्षन् गिरिसादेशं स्ववीर्यनशनं कुधी तस्योषा नाम दुहिता स्वप्ने प्राद्युम्नां रतिं कन्या लभतकान्तेन प्राग्दृष्टसुतेन सा तत्र तमपश्यन्तीं क्वासिकान्तेति वादिनी सखीनां मध्ये उत्तस्थो बेहुला व्रीडिता वृषं बाणस्य मन्त्री कुभाण्डश्चित्रलेखा च तत्सुता साख्यमपृच्छकीमुषां कौतूहलसमन्विता कं त्वं मृगयसे शुभ्रू कीदृशस्ते मनोरथा हस्तग्राहं न तेऽद्यापि राजपुत्रकुलच्छये उषोवाच दृष्टा कश्चिन्नरा स्वप्ने श्यामकमललोचना पीतावसा बृहद्दा बाहुर्योषितां हृदयङ्गमा तमहं मृगैकान्तं पायित्वाधरं मधुपापि याता स्पृहन्तीं क्षिप्त्वा महावृजनावृणवे चित्रलेखोवाच व्यसनं तेव करसामि त्रिलोक्यां यदि भाव्यते तामान्यस्य नरं यस्ते मनोहरता तमादिश इत्युक्ता देवगन्धर्वसिद्धचारणपन्नगानदैत्यविद्याधरान् यक्षान् मनुजांस यथा लिखत मनुजेषु च सा वृष्णीन् सूरमान् कन्दुद्भिम् विलिखत रामकृष्णो च प्रद्युम्नं वीक्षलज्जिता अनिरुद्धं विलिखितं वीक्षो सा वाङ्मुखी हिर्या सोऽयसावसावीति प्राहास्यमाना महीपते चित्रलेखा तमाज्ञाय पौत्रं कृष्णस्य योगिनी
ययो विहासया राजन् द्वारकां कृष्णपालितां तत्र सुप्तं सुपर्यङ्के प्रादुम्नियोगमास्थिता गृहीत्वा शोणितपुरं सख्यं प्रियमदर्शयत् सा च तं सुन्दरवरं विलोक्य मुदितानना दुष्प्रेक्षे स्वगृहे पुंभिरेमि प्राद्युम्ना समम् पारार्घवासास्त्रगन्धधूपदीपासनादिभिः पानभोजनभक्षैश्च वाक्यैः शुश्रूषयार्चिता गूढा कन्यापुरे सत्प्रवृद्धस्नेहया तया नाहर्गणान् समुपदे ऊषयापहृतेन्द्रिया तां तथा यदुवीरेण भुज्यमानां हतव्रतां हेतुभिर्लक्ष्याञ्च क्रूरा प्रीता दुरवक्षदैः वटा आवेदयाञ्चक्रुराजंस्ते दुहितुर्वयं विचेष्टितं लक्षयामा कन्यायाः कुलदूषणम् अनपायिभिरस्माभिर्गुप्तायास्य गृहे प्रभो कन्याया दूषणं पुंभिर्दुष्प्रेक्षाया न विद्महे ततः प्रविदितो बाणो दुहिता श्रुतदूषणा त्वरितः कन्यकागारं प्राप्तो द्राक्षितयदूद्वहम् कामात्मजं तुं भुवनैकसुन्दरं श्यामं विसङ्गाम्बरमं भुजेक्षणं व्राद्भुजं कुण्डलकुन्तलस्तिसां स्मितावलोकेन च मण्डिताननं दिव्यन्तमक्षयप्रिया विनम्रया तदङ्गसङ्गस्तनकुङ्कुमस्रजं बाहुर्दधानं मधुमल्लिकाश्रितां तस्याग्रयासीनमवेक्ष्य विस्मिता समतं प्रविष्टं व्रतमाततायैर्भटैर्नीकैरवलोक्य माधव उद्यम्य मौर्वं परिघं व्यवस्थितो यथान्तको दण्डधरो जिघांसया जिघृक्षया तान् परितः प्रसर्पतः सूनो यथा सूकरयूथपोहनत् ते हन्यमाना भगवान् विनिर्गता निर्विन्नमूर्धोर्भुजा प्रदद्रुदुः तं नागपाशैर्वल्लीनन्दनो बली न तं स्वसैन्यं कुपितोपबन्ध ऊषाभ्रशं शोकविषादविहुलाबन्धं निशम्याश्रुकलाक्षरोदिशीत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धबन्धो नाम द्विषष्टितमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ 63 श्रीशुक उवाच अपश्यतां चानिरुद्धं तन्बन्धो नाम च भारत चत्वारो वार्षिका मासा व्यतीतयुरनुशोचताम् नारदात् वार्तां वध्यस्य कर्मजा प्रयुषोणितं पुरं वृष्णया कृष्णदेवताः प्रद्युम्नो युधानस्य गदा साम्भोतसारणा नन्दोपनन्दभद्रादा रामकृष्णानुवर्तिना अक्षौहिणीभिर्द्वादशभिर्समेता सर्वतो दिशं रुरुन्धुर्बाणनगरं समन्तात् सात्वतर्षभा भज्यमानपुरोद्यानं प्राकाराट्टालगोपुरं प्रेक्ष्यमाणोर्विशाविष्टस्तुल्यसैन्योभिर्निर्ययो बाणार्थे भगवान् रुद्रा ससुतविप्रमथैर्वृता आरुध्य नन्दिवृषभं युधे रामकृष्णयो आसीत् सुतमुलं युद्धम् अद्भुतं रोमहर्षणं कृष्णशङ्करयो राजन् प्रद्युम्नो गयोरपि कौम्भाण्डकूपकर्णनाभ्यां बलेन सह संयुगः साम्बस्य बाणपुत्रेण बाणेन सह सात्यकेः ब्रह्मादयासुराधीशा मुनयः सिद्धचारणा गन्धर्वाप्सरसो यक्षा विमानैर्द्रष्टुमागमन् शङ्करानुचराक्षौरिर्भूर्ते प्रमथगुह्यकान् डाकिनीयादुधानस्य वेतलान् सविनायकान् प्रेतमातरेऽपि सांसास्य कूष्माण्डान् ब्रह्मराक्षसान् द्रावयामास तीक्ष्णाग्रैः शरधा साङ्ग्रधनश्च्युतैः पृथग्विधान् प्रायुङ्क्तपिनाकस्त्राणि साङ्ग्रणे प्रत्यस्त्रैः समयामास साङ्ग्रपाणिविस्मितः
सांग्रपाणिर्विस्मिता ब्रह्मास्त्रस्य ब्रह्मास्त्रं वायवस्य च पार्वतम् आग्नेयस्य पारजन्यं नैजं पाशुपतस्य च मोहित्वा तु गिरिसंभ्रम्भ्रेणास्त्रसंहितं बाणस्य प्रतनां सौरिर्जघानासीगदेषुभिः स्कन्धा प्रद्युम्नबाणो घैरद्यमान समन्ततः अचग्विमुञ्चन् गात्रे व्यासिखिनापाक्रमद्रणात् कुम्भाण्डाकूपकर्णस्य पेततुर्मुसलार्दितौ दुद्रुवस्तु तदीकानि हतनाथानि सर्वथा विशीर्यमाणं सबलं दृष्ट्वा बाणयोद्यमर्षणा कृष्णम् अभ्यद्रवत् सङ्ख्येरतिहित्यैव सात्यकिम् धनुंस्याग्रस्य युगपद्बाणा पञ्चशतानि वै एकैकस्मिन् शरौ द्वौ सन्दधेररणदुर्मदा तानि चिक्षेद भगवान् धनुंसि युगपद्धरिः सारथिं रथमंश्वांस्य हत्वा शङ्खं पूरयत् तन्माता कोटरा नाम्नो नग्ना मुक्तशिरोरुहा पूर्ववतस्थे कृष्णस्य पुत्रप्राणरिरक्षया ततस्त्रिरङ्गमुखो नग्नाम निरीक्षन् गदाद्रजा बाणस्य तावद्विरथश्छिन्न धन्वा विशत्पुरं विद्रावितो भूतगणे ज्वरस्तु त्रिशिरास्त्रिपात् अभ्यधावत दासार्यं दहन्निव दिशो दश अथ नारायणो देवस्तं दृष्ट्वाभ्यसृज्य ज्वरं माहेश्वरो वैष्णवस्य युधाते ज्वरावो माहेश्वरा समाक्रन्दन् वैष्णवेन बलार्दिता अलब्ध्वा भयमन्यन्त्रभीतो माहेश्वरो ज्वरा शरणार्थी ऋषिकेशं दुष्टावो प्रेताञ्जलिजुर्वाच नमामि त्वानन्दशक्तिं परेशं सर्वात्मनं केवलं ज्ञप्तिमात्रं विश्वोत्पत्तिस्थानसंरोधहेतुं यद्यत् ब्रह्मलिङ्गं प्रशान्तं कालो दैवं कर्मजीवा स्वभावो द्रव्यं क्षेत्रं प्राणात्मा विकारा तत्साङ्गातो बीजरोहप्रवाहः तन्मायसा तन्निषेधं प्रपद्येः नानाभावैर्लीययोपपन्नैर्देवान् साधुल्लोकसेतून् बिभर्षि हन्युष्यमार्गान् हिंसया वर्तमानान् जन्मस्तत्ते भारहाराय भूमेः तप्तोऽहं तेजसा दुःसहेन शान्तो गृह्णातुल्वणेन ज्वरेण तावत्तापो देहिनां तेङ्घ्रिमूलं नो सेवेरन्यावदासानुबद्धाः। श्री भगवान उवाच त्रिशिरस्ते प्रसन्नोऽसि भेतु मे मज्वराद्भयं यो न विस्मरति संवादं तस्य त्वन्भवेद्भयम् इति युक्त्योच्युतमानस्य गतो माहेश्वरो ज्वरः बाणस्तु रथमारूढा प्राज्ञाद्योत्स्यञ्जनार्दनम् ततो बाहुसहस्रेण नानायुधधरोऽसुरो मुमोच परं क्रुद्धो बाणशक्रायुधे नृप तस्यास्त्रस्त्राण्यसकृच्चक्रेण शूरनेमिना चिक्षेद भगवान् बाहुन् शाखा इव वनस्पतेः बाहुषु छिद्यमानेषु बाणस्य भगवान् भवा भक्तानुकम्प्य मुप्रज्य चक्रायुधं भासत। श्रीरुद्रवाच त्वयि ब्रह्म परं ज्योतिर्गूढं ब्रह्मणिवाङ्मये यं पश्यन्त्यमलात्मान आकाशमिव केवलं नाभिर्नभो अग्निर्मुखमम्बुरेतुर्दौ शीर्षमासासु तिरङ्गगृहुर्भिः चन्द्रो मनो यस्य ददर्कयात्मा अहं समुद्रो जठरं भुजेन्द्रा रोमाणि यस्सौषधयोऽम्बुवाः केशाविरिञ्चो धिषणा विसर्गा प्रजापतिर्हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः तवावतारोऽयं कुण्ठधामन् धर्मस्य गुप्तै जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि सप्त त्वमेकयात्या पुरुषोऽद्वितीयस्तुर्या स्वदृग्हेतुर्हेतुरीशा प्रतीयसेथापि यथा विकारं स्वमायया सर्वगुणप्रसिद्ध्यै यथैव सूर्यापि छाया स्वया छायां च रूपाणि च सञ्चकास्ति एवं गुणेनापि हितो गुणांस्त्वमात्मप्रदीपो गुणिनस्य भूमन् यन्माया मोहितधिया पुत्रधारिगृहादिषु उन्मञ्जन्ति निमञ्जन्ति प्रसक्ता व्रजिनार्णवे देवदत्तमिमं लब्धं निर्लोकं अजितेन्द्रिया
यो नाद्रियेत तत्पादौ सा शोचौ ह्यात्मवञ्चका यस्त्वां विसृजते मर्त्यात्मानं प्रियमीश्वरम् विपरेन्द्रियार्थार्थं विस्मृत्यमृतं तजन् अहं ब्रह्मात् विबुधा मुनयश्यामलाशयाः सर्वात्मना प्रपन्नास्त्वामात्मनं प्रेष्ठमीश्वरम् तं त्वां जगत्स्थित्युदायान्तहेतुं समं प्रशान्तं श्रूयदात्मदैवम् अनन्यमेकं जगदात्मकेतं भवापवर्गाय भजामदेवम् अयं ममेष्टो दयितो न वर्ति मया भयं दत्तमुमस्य देव सम्पाद्यतां तद्भवता प्रसादो यथा हि ते दैत्यपदौ प्रसादः श्रीभगवानुवाच यदात भगवन्स्त्वं न करवाम प्रियं तव भवतो यद्व्यवसितं तन्मे साध्वनुमोदितम् अवध्योऽयं ममाप्यस्य वैरोचनीसुतोऽसुरः प्रह्लादाय वरो दत्तो न बध्यो मे तवान्वयः दर्भोपशमनायास्य प्रवृक्णावाहवो मया सूदितं च बलं भूरि यच्च भारायितं भुवा चत्वारोऽस्य भुजाः शिष्टा भविष्यन्त्यजरामराः पार्षदमुख्यो भवतो न कुतश्चिद्वयोऽसुराः इप्तिलब्धा भयं कृष्णं प्रणम्य शिरसासुरा प्रादुं निम्रतमारोप्य सवध्यासामुपानयत् अक्षौहिण्या परिवृतं सुवासा समलङ्कृतं सपत्नीकं पुरस्कृत्य ययौ रुद्रानुमोदिता स्वराजधानीं समलङ्कृतां ध्वजैः सतोरणैर्च्युतिमार्गचत्वराम् विवेश संख्वानकन्दुदुभिस्वनैरभ्युद्यतः पौरसृवद्विजातिभिः य एवं कृष्णविजयं शङ्करेण च संयुगं संस्मरेत् भ्रातरुत्थाय न तस्य स्यात् पराजयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे निरुद्धानयनं नाम 63तमोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ 64तमोऽध्यायः। श्रीशुकुवाच एकदो पवनं राजं जगमर्युदकुमारकाः विहर्तुं साम्प्रद्युम्नं चारुभानुगदादया क्रीडित्वा सुचिरं तत्र विचिन्वन्तापिपासिता जलं निरुदके कूपे ददृशो सत्त्वमद्भुतं त्रिकलासं गिरिनिभं वीक्ष्य विस्मितं मानसाः तस्य चोद्धरणे यत्नं चक्रुस्ते कृपयान्विताः चर्मजैस्तान्तवैपाशैर्बद्ध्वा पतितमर्भकाः न शक्नुवन् समुद्धर्तुं कृष्णायाश्चक्षुरुत्सुकाः तत्रागत्यारविन्दाक्षो भगवान् विश्वभावनः बीजोजहारवामेन तं करेण सलीलया सायुक्तमश्लोककराभिमृष्टो विहाय सद्याकृककलासरूपं सन्तप्तचामीकरचारुवर्ण स्वर्गयद् अद्भुतालङ्करणाम्बरस्रग् पप्रच्छ विद्वानपि तन्निदानं जनेषु विख्यापयितुं मुकुन्दः कस्त्वं महाभागवरेण्यरूपो देवोत्तमं त्वां गणयामि नूनं दशामि मां वा कथमेन कर्मणा सम्प्रापितोऽस्य तदर्हा सुभद्र आत्मानमाख्याहि विवित्सतां नो यन्मन्यसेना सममत्र वक्तुम्। श्रीशुकुवाच इति यस्म राजा सम्पृष्टा कृष्णेनानन्तमूर्तिना माधवं प्रणिपत्याः किरीटेनार्कवर्चसा नृगुवाच रघो नाम नरेन्द्रोऽहम् इक्ष्वाकुतनया प्रभो दानि स्वाख्यायमानेषु यदिति कर्णमस्पृशं
किं नु ते अवितं नाथ सर्वभूतात्मसाक्षिणः कालेनाव्याहृतदृशो वक्षेत् तथापि तवाज्ञया यावत्यासिक्ता भूमिर्यावत्यो दिवितारकाः यावत्यो वर्षधाराश्च तावदतीर्ददास्मगाः पयस्वनिस्तरुणीशीलरूपगुणोपपन्ना कपिला हेमशृङ्गी न्यायार्जितारूप्य खुरासवत्साधुकूलमालाभरणा ददामहम् स्वलङ्कृतोभ्यो गुणशीलवद्भासीदत्कुटुम्बेभ्यरितव्रतेभ्यः तपाश्रुतब्रह्मवदान्यसद्भ्यः प्रादामुभ्यो द्विजपुङ्गवेभ्यः गोभूहिरण्यायतना स्वहस्तिना कन्या सदाशिस्तिलरूप्यशय्याः वासांसि रत्नानि परीक्षदान् रथा निष्टं च यैक्वेश्चरितं च पूर्तं कस्यचिद्विजमुखस्य भ्रष्टा गौर्मम गोधने सम्पृक्ता विदुषा सा च मया दत्ता द्विजातये तामनीयमानां तत्स्वामी दृष्टवाच ममेति तं ममेति प्रतिग्राह्याः नृगो मे दत्तवानिति विप्रौ विवदमानौ मामुचतु स्वार्थसाधकौ भवान् दातापहर्तेति तच्छ्रुत्वा मे भवद्भ्रमः अनुनीतावुभौ विप्रौ धर्मकृच्छ्रगतेन वै गवामलक्ष्यं प्रकृष्टानां दास्यामेषां प्रदीयताम् भगवना भवन्तावनुगृहीतां किङ्करस्याभिजानतः समुद्धरन्तमाकृक्षात् पतन्तं निरेशुचौ नाहं प्रतीक्षै राजन्नित्युक्ता समा साम्यपाक्रमत् नान्यद्गवामप्ययुतमीक्षामीत्यपरो ययौ एतस्मिन्नन्तरे यामिर्दूतैर्नीतो यमक्षयम् यमेन पृष्टस्तत्राहं देवदेव जगत्पते पूर्वं त्वमशुभं भुङ्क्षे उताहो नृपते शुभं दानान्तं दानस्य धर्मस्य पश्ये लोकस्य भास्वता पूर्वं देवाशुभं भुञ्जयति प्राहपतेति सा तावद् द्राक्षमात्मानं कृकलासं पतनप्रभोः ब्रह्मण्यस्य वदान्यस्य तव दासस्य केशवः स्मृतिर्नाद्यापि विध्वस्ता भवत् सन्दर्शनार्थिना सत्वं कथं मम विभो अधिपतः परात्मा योगेश्वरैः श्रुतिर्दशामलहृद्विभाव्या साक्षाददोक्षज उरुव्यसनादबुद्धेर्स्यान्मेनुग्रस्य इयस्य भवापवर्गः देवदेव जगन्नाथं देवदेव जगन्नाथ गोविन्द पुरुषोत्तम नारायण ऋषिकेश पुण्डश्लोकाय च्युतव्ययः अनुजानीहमाकृष्णं यान्तं तेव गतिं प्रभो यत्क्वापि सतश्चेतो भूयान्मे त्वत्पदास्पदम् नमस्ते सर्वभावाय ब्रह्मणेऽनन्तशक्तये कृष्णाय वासुदेवाय योगानां पतये नमः इति उक्त्वा तं परिक्रम्य पादौ स्पृष्टा स्वमौलिना अनुज्ञातो विमानाग्र्यम् आरुहत पश्यतां नृणां कृष्णापरिजनं प्राह भगवान् देवकीसुता ब्रह्मण्यदेवो धर्मात्मा राजन्यानुशिक्षयन् दुर्जरं बत ब्रह्मस्वं भुक्तमग्निर्मनागपि तेजीयसोऽपि किमुतराज्ञामीश्वरमानिनां नाहं हालाहलं मन्ये विषं यस्य प्रतिक्रियाः ब्रह्मस्वं हि विषं प्रोक्तं नाशप्रतिविधिर्भुवि हिनस्ति विस्महत्तारं वैरद्विप्रशाम्यति कुलं समूलं दहति ब्रह्मस्वारिणिवपावका ब्रह्मस्वं दुरनुज्ञातं भुक्तं अन्तिमत्रिपुरुषं प्रैषयतु बलाद्भुक्तं ददपूर्वान् दशापरान् राजानो राजलक्ष्मण्यान्ध्यात्मपातं विचक्षते
निरयं ते अभिमन्यन्ते ब्रह्मस्वं साधुबालिशाः गृह्णन्ति यावतः पांसून् क्रन्दन्तामश्रुबिन्दवः विप्राणां रतिवृत्तानां वदान्यानां कुटुम्बिनां राजानो राजकुल्यास्य तावतोऽब्धा निरङ्कुशाः कुम्भीपाकेषु पच्यन्ते ब्रह्मादायापहारिणः स्वदत्तां परदत्तां वा ब्रह्मवृत्तिं हरेच्छया षष्टिवर्षसहस्राणि विष्ठायां जायते कृमिः न मे ब्रह्मधनं भूयाद् यद्यग्रध्वादल्पायुषो नराः पराजितासुता राजन् भवन्त्युद्विजिनो अहं विप्रं कृतागसमपि नैवं द्रुह्यत मामकाः नतं बहुसपन्तं वा नमस्कुरत नित्यशा यथाहं प्रणमे विप्राननुकालं समाहिता तथा नमत यूयं चायोन्यथा मे सदण्डभाक् ब्राह्मणार्थो ह्यपहृतो हरतारं पातयत्यद्धा अजानन्तं विहेनं मृगं ब्राह्मणगौरिव इवं विश्राव भगवान् मुकुन्दो द्वारकौकसा पावनः सर्वलोकानां विवेश निजमन्दिरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे नृगोपाख्यानं नाम चतुष्षष्टितमोऽध्यायः अथ पञ्चषष्टितमोऽध्यायः श्रीशुकुवाच बलभद्रा कुरुश्रेष्ठ भगवान् रथमास्थिता सुहृदृक्षुरुत्कण्ठा प्रयौ नन्दगोकुलं परिस्वक्तिश्चिरोत्कण्ठैर्गोपैर्गोभिर्भिरेव च रामोऽभिवाद्य पितरा वासीभिरभिनन्दितः चिरं न पाहि दासार्य सानुजो जगदीश्वरा इत्यारोप्याङ्गमालिङ्ग्य नेत्रैः शिशिचतुर्जलैः गोपवृन्दांस विधिवद् यविष्ठैरभिवन्दितः यदा यथा वयो यथा संज्ञं यथा सम्बन्धमात्मना समुपेत्याथ गोपालान् हास्यहस्तग्रहादिभिः विश्रान्तं सुखमासीनं प्रपक्षुपर्युपागताः पृष्टाशानामयं स्वेषु प्रेमगदगदया गिरा कृष्टे कमलपत्राक्षे सन्न्यस्त्याखिलराधसा कञ्चिन्नो बान्धवा राम सर्वे कुशलं मासते कच्चित् स्मरत नो राम यूयं दारसुतान्विताः दिष्ट्या कंसो हता पापो दिष्ट्या मुक्ता सुहृज्जनाः निहत्य निर्जित्य रूपीन् दिष्ट्या दुर्गं समाश्रिताः गोप्यो हसन्त्या प्रपृक्षु रामसन्दर्शनादृताः कच्चिदास्ते सुखं कृष्णा पुरस्त्रीजनवल्लभा कच्चित् स्मरति वा बन्धून् पितरं मातरं च सः अप्यसो मातरं द्रष्टुं सकृदप्यागमिष्यति अद्पिवा स्मरते अस्माकं मनुसेवां महाभुजा मातरं पितरं भ्रातरं पत्नीन् पुत्रान् स्वस्त्रीरपि यदर्थे जहिमदासार्यं दुस्त्यजान् स्वनजनान् प्रभो तान् सद्यः परित्यज्य गताः सच्छिन्न सौहृदा कथं नु तादृशं स्त्रीभिर्न श्रद्धीयेत भासितं कथं नु गृह्णन्त नवस्थितात्मनो वचा कृतघ्नस्य बुधा पुरस्त्रियः गृह्णन्ति वै चित्रकथस्य स्मितावलोक्ष्वसितस्मरातुराः किं नस्तत्कथया गोप्या कथा कथयता परा यात्यस्माभिर्विना कालो यदि तस्य तथैव नः इति प्रहसितं सौरैर्जल्पितं चारुवीक्षितं गतिं प्रेम परिस्वङ्गं स्मरन्त्यं रुरुदुश्रिया सङ्कर्षणस्था कृष्णस्य सन्देशैर्हृदयङ्गमय्य सान्त्वयामास भगवान् नानानुनयकोविदः द्वौ मासौ तत्र चावत्सीन्मधुमाधमेव च रामाचपासु भगवान् गोपीनां रतिमावहन् पूर्णचन्द्रकलावृष्टे कौमुदी गन्धवायुना यमुनोपनेरे मे सेविते श्रीर्गणैर्वृतः
वरुणप्रेषिता देवी वारुणी वृक्षकोटरात् पतन्ती तद्वनं सर्वं स्वगन्धेनाध्यवासयत् तं गन्धं मधुधाराया बाहुनोपहृतं बलः आघ्नायोपगतस्तत्र ललनाभिसमं पपौः उपगीयमानचरितो वनिताविर्हलायुधः वनेषु विचरत शिवो मदविवललोचनः सृग्वेगकुण्डलो मत्तो वैजयन्त्या च मालया बिभ्रति स्फीतमुखाम्भोजं स्वेदप्रालेयभूषितं सा आजुहाव यमुनाजलक्रीडार्थमीश्वरः निजं वाक्यं मनाधृत्य मत्तेत्यापगां बलः अनागतां हलाग्रेण कुपितो विचकर्षः पापे त्वं ममावज्ञायन्नायासि मायाहुता निःसे त्वां लाङ्गलाङ्ग्रेण सतदा कामचारिणीम् एवं निर्वर्तिता भीता यमुना यदुनन्दनम् उवाच चकिता वाचं पतिता पादयोर्नृप राम राम महाबाहो न जानो तव विक्रमं यस्यैकांशे निबिधृता जगति हि जगतः पते परं भावं भगवतो भगवन्मां जानतीं भोक्तुमर्हसि विश्वात्मन् प्रपन्नां भक्तवत्सलः तयो विमुच्यते यमुनायाचितो भगवान् बलः विजगाः जलस्त्रीभिः करेणुभिरिभेभराट् कामं बृहत् सलिलातुत्तीर्णायासिताम्बरे भूषणानि महारणानि ददौ कान्तिः सुवासरसं वसित्वा वाससि नीले मालामामुच्य काञ्चनीं रेजे स्वलङ्कृतो लिप्तो माहेन्द्र इव वारणः अद्यापि दृश्यते राजन् यमुना कृष्टवर्त्मना बल्यास्यानन्तवीर्यस्य वीर्यं सूचयति वहि एवं सर्वाणि सायाता एकैकरमतो व्रजे एकेव रमतो व्रजे रामस्याक्षिप्तचित्तस्य माधुर्यै व्रजयोषिताम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेव विजये यमुनाकर्षणं नाम 65तमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ 66तमोऽध्याय। श्रीशुकवाच नन्दव्रजं गते रामो करुषाधिपतिर्नृप वासुदेवहमित्यज्ञो दूतं कृष्णाय प्रयाहिणोत् त्वं वासुदेवो भगवान् अवतीर्णो जगत्पति इति प्रस्तोभितो बालर्मेण आत्मानमच्युतम् दूतं च प्रायिणोन्मन्दा कृष्णाया व्यक्तमर्थमने द्वारकायां यथा बालो नृपो बालकृतो बुधा दूषस्तु द्वारकामेत सभायामास्थिता प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत् वासुदेवतीर्णोऽहमेकमेव न चापरा भूतानामनुकम्पार्थं त्वं न मिथ्याविधां त्यज यानि त्वमस्मिच्चिह्नानि मौढ्याद् बिभर्षि सात्वत त्यक्त्वैहमा त्वं शरणं नो चेत् देहि ममाहवहम्। श्रीशुकवाच कथनं तदुपाकरणं पौण्ड्रक्यस्याल्पमेधसा उग्रसेनादया सभ्या उच्चकैर्जहसुस्तदा उवाच दूतं भगवान् परिहासकथामनु उत्सङ्ख्ये मूढचिह्नानि यस्त्वमेवं विकथसे मुखं तदभिधायाज्ञ कङ्कगृहद्रवटैर्वृतः शशिसेहतस्तत्र भविता शरणं सुनाम् इति दूतस्तदाक्षेपं स्वामिने सर्वमाहरत् कृष्णोऽपि रथमास्थाय काशीम् उपजगामः पौण्ड्रकोऽपि तद्युद्योगम् उपलभ्य महारथः औक्षोहिणीभ्यां संयुक्तो निश्चक्राम पुराद्रुतम् तस्य काशीपतिर्मित्रं पार्ष्णो ग्राहोन्वया नृप अक्षौहिणीभिस्तस्भिर्पश्यति पौण्ड्रकं हरिः। शङ्खार्यसिकदासाङ्घ्रिश्रीवत्सादुपलक्षितं बिभ्राणं कस्तुभमणिं वनमाला विभूषितम् कौशेयवाससी पीते वसानं गरुणध्वजम् अमूल्यमौल्याभरणं स्फुरन्मकरकुण्डलं दृष्ट्वा तमात्मानं तुल्यवेषं कृतमास्थितम्
यथा नटं रङ्गगतं विजहास व्रजं वृषं हरिशूलैर्गदा विपरिगैः शक्त्यैरिष्टिप्रासतोमरैः अस्भिः पक्षिशैर्बाणैः प्राहरन्नरयो हरिं कृष्णस्तु तत्पौण्ड्रक्य काशीराजयोर्बलं गजस्यन्दनवाजिपत्तिमत् गदासि चक्रे सुभिरार्य यद्वृषं यथा युगान्ते युधभुक् पृथक् प्रजाः आयोधनं तद्रथवाजिकुञ्जरद्विपत्खरोरे खरोष्ट्रैरण्याखण्डितैः बभौचितं मोदवहं मनस्विनामात्क्रीडनं भूतपतेरिवोल्बणम् अथाह पौण्ड्रकं सौरिभोर्भो पौण्ड्रक यद्भवान् दूतवाक्येन मामाह तान्याश्रण्याण्युत्सृजामि ते त्याजयिष्ये अविधानं मे यत्त्वयाज्ञवृषाधृतं व्रजामि शरणं ते अद्य यदि नेक्ष्यामि संयुगम् इति क्षिप्त्वा सितैर्बाणैर्विरथीकृत्य पौण्ड्रकं शिरोऽवृष्यद्रथाङ्गेन वज्रेणेन्द्रो यथा गिरे तथा काशीपते कायाक्षिरौत्कृत्य पत्रिभिः न पातयत काशीपुर्यां पद्मकोशमिवानिला एवं मत्शरणं हत्वा पौण्ड्रकं ससखं हरिद्वारकामाविशत्सिद्धैर्गीयमानकथामृता सा नित्यं भगवद्ध्यानप्रध्वस्ताखिलबन्धना बिभ्राटस्य हरेराजन्स्वरूपं तन्मयोऽभवत् हिरापतितम् आशिरापतिमालोक्य राजद्वारे सकुण्डलं किमिदं कस्य वा वक्रमितं संशिष्य रेजनाः राज्ञा काशीपतिर्ज्ञात्वा महिष्या पुत्रबान्धवाः पौराशः हता राजन्नाथनाथेति प्रारुदन् सुदक्षिणस्तस्य सुतः कृत्वा संस्थाविधुं पितुः निहत्य प्रतिर्हन्तारं यास्याम्यपचितिं पितुः इत्यात्मनाभिसन्धाय सोपपाद्यो महेश्वरं सुदक्षिणो अर्चयामास परमेण समाधिना प्रीतो विमुक्ते भगवांस्तस्मै वरं ददाद्भवः प्रीत्ययन्त्रवधोपायं सब्रे वरमहीप्सितं दक्षिणाग्निं परिच्चर ब्राह्मणैः सममृत्युजम् अभिसारविधानेन सा चाग्निं प्रमथैर्वृता साधिष्यति संकल्पं ब्रह्मण्डे प्रयोजिता इत्यातिष्ठस्तथा चक्रे कृष्णाया विचरन् वृत्तिः तयोऽग्निरुदिता कुण्डान्मूर्तिमानतिभीषणा तप्तताम्रशिखाश्मश्रुरङ्गारोदाङ्गारिलोचना दंष्ट्रोऽग्रभ्रुकुटीदण्डकठोरास्या स्वजीवया आलियन् सृग्गणेनग्नो बिन्दुन्वस्त्रिं शिखं ज्वलन् पद्भ्यां तालप्रमाणाभ्यां कम्पयन्नवनीतलं सोऽभ्यधावद्वृतो भूतैर्द्वारकां प्रदहन् दिशा तमाविचारदहन् मायान्तं द्वारककौकसा विलोक्य तत्र सुसर्वे वनदाहे मृगा यथा अच्छैसभायां क्रीडन्तं भगवन्तं भयातुरा त्राहि त्राहि त्रिलोकेश वहने प्रदहता परं श्रुत्वा तज्जनवैक्लव्यं दृष्ट्वा स्वानां च साध्वसं शरण्या सम्प्रहस्याः मा भयेष्टेत्यवितास्म्यहम् सर्वस्यन्तार्बहि साक्षीकृत्यां माहेश्वरीं विभुं विज्ञाय तद्विघातार्थं पार्श्वस्थं चक्रमादिशत् तत् सूर्यकोटिप्रतिभं सुदर्शनं जाज्वल्यमानं प्रलयानलप्रभं स्वतेजसाखं ककुभोऽथ रोदसी चक्रं मुकुन्दास्त्रमथाग्निमार्दयत् कृत्यानलः प्रतिहता सरथाङ्गपाणेरस्रवचसा संरभभग्नमुखो निवृत्तः वाराणसी परिसमेत सुदक्षिणं तं सात्विकजनं समुदहत स्वक्रतो विचारा चक्रं च विष्णो तदनुप्रविष्टं वाराणसी साट्टसभालयापणां सगोपुराट्टालककोष्ठसङ्कुलां सकोसहस्त्यस्वरथान्नशालाम् दग्ध्वा वाराणसीं सर्वां विष्णोश्चक्रं सुदर्शनं भूयः पार्श्वोपातिष्ठत् कृष्णस्याक्लिष्टकर्मणा यायेतच्छ्रवान्
याएतच्छ्रवायेन्मर्द उत्तमश्लोकविकर्मम समाहितो वा शृणुयात् सर्वपापैर्प्रमुच्यते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पौण्ड्रकादिवधो नाम षट्षष्टितमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ सप्तषष्टितमोऽध्यायः। राजोवाच भूयोऽहं श्रोतुमिच्छामि रामस्याद्भुतकर्मणः अनन्तस्याप्रमेयस्य यदन्यत् कृतवान्। प्रो श्रीशुकवाच नरकस्य सखा कश्चित् द्विविधो नाम वानरः सुग्रीवः सचिवः वृषोऽथ भ्राता महेन्द्रस्य वीर्यवान् सङ्ख्युषोऽपि तं कुर्वन् वानरो राष्ट्रविप्लवम् पुराग्रामान् घोषान्नदहृद बहिर्निमुत्सृजन् क्वचित् सा शैलानुपाट्यैर्देशान् संशोधयत् आनर्तान् सुतरामेव यत्रास्ते मित्रः हरिः। क्वचित् समुद्रमध्यस्थो दुर्भ्यामुत्क्षिप्य तज्जलम् देशान्नागायुधप्राणो वेलाकुलान् मञ्जयत् आश्रमान् ऋषिमुख्यानां कृत्वा भगवनस्पतीन् अदूषयक्षन् कृन्मूत्रैरग्नीन् वायतानि कान्खला पुरुषान् योषितो द्रप्ताक्ष्माभृतद्रोणी गुहासु सा निक्षिप्य चाप्याधाक्षैलैपेशस्कारीव कीटिकम् एवं देशान् विप्रकुर्वन् दूषयंस कुलस्त्रिया श्रुत्वा सुललितं गीतं गिरिं रैवतकं ययौ तत्रापश्यत् यदुपतिं रामं पुष्करमालिनं सुदर्शनीय सर्वाङ्गं ललनायूथमध्यगं गायन्तं वारुणीं पीत्वा मदभिवलोचनं बिभ्राजमानं बभुषा प्रभिन्नमिवारणं दृष्ट्वा शाकमृगा शाखामारूढा कम्पयन् द्रुमान् चक्रे किलकिला शब्दमात्मानं सम्प्रदर्शयन् तस्य धाष्टं कफेर्वीक्षं तरुणो जाति चापलाः ह्यस्य प्रिया विजः सुरबलदेव परिग्रह ताहेलयामास कपिभिर्भूक्षेपै सम्मुखादिभिः दर्शयन् सुगदं तासां रामस्य च निरीक्षता तं ग्राम्णं प्राहरत् क्रुद्धो बलाप्रहृताम्बरा सवञ्चित्वा ग्रामाणां मदिराकलशं कपि गृहीत्वा हेलयामास धूर्तस्थं कोपयन् हसन् निर्विद्यकलसमुष्टो वांस्यास्या पालयद्बलं कदर्थीकृतबलवान् विप्रचक्रे मदोद्धतः तं तस्याविनयं दृष्ट्वा देशांस तदुपद्रुतान् क्रुद्धो मुसलमादत्त हलं चारिजघांसया दिवदोऽपि महावीर्या शाल्यमुद्दिश्य पाणिना अभ्येत तरसा तेन बलं मूर्धन्ते ताडयत् तं तुं सङ्कर्षणो मूर्धि पतन्तं अचलो यथा प्रतिजग्राह बलवान् सुनन्देनाहन्नञ्च तं मुसलाहात्मस्तिको विरेजे रक्तधार्या गिरिर्यथा गैरिकया प्रहारं नानुचिन्तयन् पुनरन्तं समुत्क्षिप्य कृत्वा निष्पत्रमोजसा तेनाहनत क्रुधस्तं सद्बला सतधान्छिनत् ततोऽन्येन रुषा जग्ने तं चापि सतशान्छिनत् एवं युद्धन् युगभुज भगवता भग्ने भग्ने पुनः पुनः आकृष्य सर्वतो वृक्षान् निर्वीक्षं करोद्वनं तमोमुञ्च शिलावर्षं बलस्योपर्यमर्षितात् तत्सर्वं चूर्णयामास लीलया मुसलायुधा सवायुतालसङ्काशो मुष्टीकृत्य कपीश्वरः आसाद्य रोहिणीपुत्रं ताभ्यां वत्सस्य रुरुजत यादवेन्द्रोऽपि तं दुर्भातित्सा मुसलाङ्गले जात्यावभ्यर्दयत् क्रुद्धा सोऽपतद्रुधिरं वमन् शङ्कम्पे तेन पतता सङ्कण्ठा सवनस्पति पर्वता कुरु शार्दूलो वायुना नौरिवाम्भसिः जय शब्दो नमः शब्दो साधु साध्युच्चापरे सुरसिद्धमुनीन्द्राणामासीत् कुसुमवर्षिणाम् एवं निहृत्य द्विविधं जगद्भक्तिकवकरावहं संस्तूयमाना भगवाजाने सुपुरम् आविशत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे
द्विविधवदनो नाम सप्तषष्टितमोऽध्याय। बोली वृंदावन बिहारी लाल की जय। अथ अष्टषष्टितमोऽध्याय। श्रीशुकुवाच दुर्योधनसुतां राजन् लक्ष्मणां समितञ्जया स्वयंवर स्थामहरथसाम्बो जाम्बवती सुता कौरवा कुपिताऊचुर्दुर्विनीतो अयमर्भकः कदर्थीकृत्य न कन्यां कामामहरद्बलाद् वदनीतेवं दुर्विनीतं किं करिष्यन्ति वृष्णया ये अस्मत्प्रसादोपचितां दत्तां नो भुञ्जते महीं निगृहीतसुतं कृत्वा यद्यस्वन्तीह वृष्णया भग्नदर्पा समं यान्ति प्राणा इव सुसंयता इति कर्णः सलोभो वीर्यज्ञकेतु सुयोधना साम्बमारे वीरेद्बद्धं कुरु वृद्धानुमोदिता दृष्टानुधावता साम्बोधार्तराष्ट्रान् महारथा प्रगृहीरुचिरं चापं तस्थो सिंहैवैकलयते ते जिङ्क्षवा क्रुद्धा तिष्ठ तिष्ठेति भाषणा आस्यादधन्विनौ बाणो कारणाग्रणे समाकिरन् सोऽपि विद्या कुरु श्रेष्ठ कुरुभिर्युर्दुर्नन्दना नामृस्य तत्चिन्त्यार्भा सिंह्या क्षुद्रमृगैरिव विस्फुर्य रुचिरं चापं सर्वान् विव्याधसायकैः कर्णादीन् षड्रथान् वीरांस्तावद्भिर्युगपत्पृथक् चतुभिश्चतुरो वाहनैकैकेन च सारथीन् रथिनस्य महेश्वासास्तंस तत्ते अभ्यपूजयन् ते तं तु ते विरथं चक्रुश्चत्वारश्चतुरो हयान् एकस्तु सारथिं जग्ने चिक्षेदान्यशरासनं तं बद्ध्वा विरथीकृत्य कृच्छ्रेण कुरु युधि कुमारं स्वस्य कन्यां च शुभ्रं जैनो विशन् तच्छ्रुत्वा नारदोक्तेन राजन् सञ्जातमन्यवा कुरून् प्रद्युद्यमं चक्रुरुग्रसेन प्रचोदिता सान्त्वयित्वा तु तान् रामा सन्नद्धान् वृष्णिपुङ्गवान् नैषत्कुरूणां वृष्णीणां कलिं अलापः जगामहास्तिपुरं रथेनादित्यवर्चसा ब्राह्मणैकुलवृद्धस्य वृद्धश्चन्द्रे विग्रहे गत्वा गजाह्वयं रामो बाहुपवनमास्थिताः उद्भवं प्रेषयामास धृतराष्ट्रं बुभुत्सया सोऽभिवन्द्याम्बिकापुत्रं भीष्मं द्रोणं च भाविकं दुर्योधनं च विवद रामम् आगतमब्रवीत् तेऽति प्रीतास्तमाग्रणं प्राप्तं रामं सुवत्तमं तमर्चयित्वा ययुः सर्वे मङ्गलमापाणया तं संगम्य यथान्यानं गामर्घ्यं च निवेदयन् तेषां ते तत्प्रभावज्ञा प्रणेमुः शिरसाबलं पदोनुकुशलिना श्रुत्वा पृष्ट्वा शिवं अनामयं परस्परमथो रामो बभासे अविक्लवं वचा उग्रसेना क्षितिशेषो यद्वाज्ञापयत् प्रभो तदव्यग्रधिया श्रुत्वा क्रुद्धं महाविलम्बितं यद्यूयं भास्त्वेकं जित्वा धर्मेण धार्मिकम् अवदनीताथ तन्नृस्य बन्धूनामैक्यकाम्यया वीर्यशौर्यबलोन्नद्धमात्मशक्तिसमं वचा कुर्वो बलदेवस्य निःसंयोचु प्रकोपिता अहो महच्चित्रमिदं कालगत्या दुरत्यया आरुरुक्षद्युपानद वै शिरो मुकुटसेवितम् एते यौनेन सम्बद्धा सा शय्यासननासना वृषणयस्तुल्यतां नीताम् अस्मद्दत्तनृपासना चामर्व्यजने शङ्खं मातपत्रं च पाण्डुरं किरीटमासनं शय्यां भुज्यन्तस्मदुपेक्षया अलं यदूनां नरदेवलाञ्छनैर्धातुं कतिपयफलैनामिवावृतम् ये अस्मत्प्रसादोपचिता हि यादवा आज्ञापयन्त्यदयगतत्र पावत् कथमिन्द्रियोऽपि गुरुभिर्विष्णुद्रोणार्जुनादिभिः अदत्तमवरुन्धेत सिंहग्रस्तं योऽर्णः। श्रीशुकुवाच जन्मबन्धुश्रियोन्नद्धमदास्ते भरतर्षभः आश्राव्यं रामं दुर्वाच्यं सभ्यापुरमाविशन् दृष्टं कुरूणां दौशील्यं श्रुत्वा वाञ्छानि चाच्युता अवोचत् कोपसन्नब्धो दुष्प्रेक्षा प्रहसन्मोहो नूनं नानामदोन्नद्धा शान्तिं नेक्षित साधवा तेषां मे प्रस्मो दण्डा पशूनां लघ्नो यथा
अहो यदून संरब्धान् कृष्णं च कुपितं शनैः सान्त्वयित्वाहमेतेषां सममीक्षन्निहा गता तम् इमे मन्दमत्या कलहा विरता खलाः तं मामवज्ञाय मुहुर्दुर्भाषान्मानिनो ब्रुवन् नोग्रसेन क्ल्यविभुर्भोज वृष्ण्यन्धकेश्वरा शक्रादयो लोकपाला यस्यादेशानुवर्तिना सुधर्माक्रम्यते येन पारिजातोऽमराङ्घ्रिपः आनीय भुजते सुसौनकिलाध्यासनार्हणा यस्य पाद्विगं साक्षात् श्रीरूपास्ते अखिलेश्वरी सनार्यत किल श्रीशो नरदेव परीक्षदान् यस्याङ्घ्रिपङ्कजरजोऽखिललोकपालैर्मौल्योत्तमैर्धतमुपासिततीर्थतीर्थं ब्रह्मा भवोऽहमपि यस्य कलाः कलायाः श्रीशोद्वयं चिरमस्य नृपासनं कं भुञ्जते कुरुभिर्दत्तं भूखण्डं वृष्णयः किल उपानः किल वयं स्वं तु कुर्वासिरः अहो ऐश्वर्यमत्तानां मत्तानामिहिमानिनाम् असंवदा गिरो रुक्षाका सहेतानुशासिता अद्य निष्कौरवीं पृथिवीं करिष्यामीत्यमर्षिता गृहीत्वा हलमुत्तस्थौ दहन्निव जगदत्रयं लाङ्गलाग्रेण नगरम् उद्विदार्यं गजावयं विचकरसुसगङ्गायां प्रहरिष्यनमर्षिता जलयानमिवाघूर्णं गङ्गायां नगरं पतत् आकृष्णमाणमालोक्य कौरवा जातसम्भ्रमा तमेव शरणं जग्मुः सकुटुम्बाजुजीवस्सवः सलक्ष्मणं पुरस्कृत्य साम्बं प्राञ्जलया प्रभुं राम राम किलाधार प्रभावं न विधामते मूढानां नाकबुद्धीनां छन्दों अर्हसतिक्रमं स्थित्युत्पत्त्यप्यानां त्वमेको हेतुर्निराश्रया लोकान् क्रीडनकाशीसक्रीडस्तस्ते वदन्ति त्वमेव मूर्धिदमनन्तलीलया भूमण्डलं बिभर्षि सहस्रमूर्धन् अन्ते च यः स्वात्मनिरुद्धविश्वासे अद्वितीयं परिशिष्यमाणः कोपस्थे किल शिक्षार्थं न द्वेषान् मत्सरात् बिभ्रतो भगवन् सत्त्वं विस्थितपालनतत्परा नमस्ते सर्वभूतात्मन् सर्वशक्तिधराभ्यः विश्वकर्मन् नमस्ते अस्तु त्वया वयं शरणं गताः श्रीशुकुवाच एवं प्रपन्नैः संविघ्नैर्पेयमानाय निर्बलः प्रसादिता सुप्रसन्नो मा भयष्टेत्यभयं ददौ दुर्योधनापारिवर्यं कुञ्जरान् षष्टिहायनान् ददौ च द्वादशतान्ययुतानि तुरङ्गमान् रथानां षट्सहस्राणि रौक्माणां सूर्यवर्चसां दासीनां निष्कण्ठीनां सहस्रं द्वित्रवत्सला कृत्यगृहीतु तत्सर्वं भगवान् सात्वतर्षभ ससुतः सस्नुषुः प्रागाश्रुवद्भिरभिनन्दिता ततः प्रविष्टा स्वपुरं हलायुधा समेतबन्धूननुरुक्तचेतसः सशंस सर्वं यद्पुङ्गवानां मध्ये सभायां कुरुषु स्वचेष्टितम् अद्यापि चापुरं हेतद् सूचयत रामविक्रमं समुन्नतं दक्षिणतो गङ्गायामनुदृश्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे हस्तिनपुरकर्षणरूपसङ्कर्षणविजयो नाम षष्टितमोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। अथ एकोनसप्ततितमोऽध्यायः। श्रीशुकुवाच नरकं निहितं श्रुत्वां तद्दोद्वाह च योषितां कृष्णेनैकेन वैरिणां तद्दिदृक्षु स्म नारद चित्रं वदैतदेकेन वपुषा युगपत् पृथग्गृहेषु दृष्टसाहस्रं श्रिया एकोदावहत् इत्युत्सुको द्वारवतीं देवर्षि द्रष्टुमागमत् पुष्पितोपमनारां द्विजालीकुलनादिताम् उत्फुल्लेन्दीवराम्भोजकौवारकुमुदोत्पलैः छुरितेषु सरस्सु च कूञ्जितामंससारसैः प्रासादलक्षैर्वभिर्जुष्टा स्फाटिकराजतैः महामरकतप्रख्यैः स्वर्णरत्नपरीक्षदैः विभक्तिरथ्यापथचत्वरापणैः शालासभा
हि रुचिरां सुरालये संसिक्तमार्गाङ्गणवीथिदेहलीं पतत्पताकाध्वजवारिता तपां तस्यामनन्तापुरं श्रीमदीर्जितं सुरवधिष्णयपैः हरे स्वकौशलं यत्र त्वष्ट्राकाशेन दर्शितं तत्र षोडशभिः सद्मशास्त्रे समलङ्कृतं विवेके सैकतमं शौर्यपत्नीनां भवनं महत् विष्टब्धं विद्रुमस्तम्भैर्वैदूर्यफलकोत्तमैः इन्द्रनीलमये कुर्यैर्जगत्या चाहद्विषः भितानिर्मित्वैस्तृष्ट्वा मुक्तादां विलम्बिभिः दान्तैरासनपर्यङ्कैर्मणियुक्तं परिष्कृतैः दासीभिर्निष्कण्ठिभिः सुवासोभिरलङ्कृतं पुंभिः सुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिर्निरस्तध्वन्ध्वान्तं विचित्रवलभिषु शिखण्डिनोऽङ्ग नृत्यन्ति यत्र विहिता गुरुधूपमक्षैर्निर्यान्तमीक्षघनबुद्धयोन्नदन्तः तस्मिन् समानगुणरूपवयसेषुवेषुर्दासी सहस्रयुतयानुसवं गृहिण्या विप्रो ददर्श समर्व्यजनेन रुक्मदण्डेन सा त्वत्पतिं परिविजयन्त्या तं सन्निरीक्ष्य भगवान् सहसोत्थिता श्रीपर्यङ्कता सकलधर्मव्रतां वरिष्ठा आनम्य पादयुगलं शिरसा किरीटजुष्टेन साञ्जलिर्विविशदासने स्वे तस्यावनिज्यचरणौ तदपासमूर्ध्या बिभ्रज्य जगद्गुरुतरोऽपि सतां पतिर्हि ब्रह्मण्डदेविति यद्गुणनामयुक्तं तस्यैव यच्चरणशौचमशेषतीर्थं सम्पूज्य देवऋषि वर्यमृषिः पुराणो नारायणो नरसखो विधिनोदितेन वाण्या विभासे मितयामृतमिष्टया तं प्राह प्रभो भगवते करवावहे किम्। नारदुवाच नैवाद्भुतं त्वयि विभो अखिललोकनाथे मैत्रीजनेषु सकलेषु दमः खलानां निःश्रेयसाहि जगति स्थिरक्षणाभ्यां स्वैरावतारुरगाय विधाम सुष्ठु दृष्टं तवाङ्घ्रियुगलं जनतापवर्गं ब्रह्मादिवृद्भिः विचिन्त्यमगाधबोधैः संसारकूपपतितोत्तरणावलम्बं ध्यायन् शराम्यनुग्रहाण यथा स्मृतिः स्यात् ततोऽन्यदा विशतगेहं कृष्णपत्न्या स नारद योगेश्वरेश्वरस्याङ्गयोगमाया विवित्सया दिव्यन्तम् अक्षयस्तत्रापि प्रियाशोद्धवनेन च पूजितः परया भक्त्या प्रत्युत्थानासनादिभिः पृष्ठश्चाविदुसेवासौ कदा यातौ भवानिति क्रियते किं नु पूर्णानां पूर्णैरस्मदादिभिः अथापि ब्रूहिणो ब्रह्मन् जन्मैतक्षोभनं कुरु स तु विस्मित उत्थाय तूष्णीमन्यगदाद्गृहं तत्राचष्टगोविन्दं लालयन्तं सुताक्षिसून् तयोऽपस्मिन् गृहे अपश्यन् मञ्जनाय कृदोत्तमम् जुह्यन्तं चाभिजाभितानाग्नियजन्तं पञ्चभिर्मखैः भोजयन्तं द्विजान् क्वापि भोजान्नवशेषितं क्वापि सन्धामुपासीनं जपन्तं ब्रह्मवाग्यतम् एकत्र चासि चरमभ्यां चरन्तं वसिवर्तमसु अश्वैर्गजैरथैः क्वापि विचरन्तं गदाग्रजं क्वचिञ्चयानं पर्यङ्के स्तूयमानं च वन्दिभिः मन्त्रयन्तं च कस्मिंश्चिन्मन्त्रभिश्चोद्भवादिभिः जलक्रीडारतं क्वापि वारमुख्यावलावृतं कुत्रचित् द्विजमुख्येभ्यो ददतं गावस्वलङ्कृताः इतिहासपुराणानि शृण्वतं मङ्गलानि च हसन्तं हास्यकथया कदाचित् प्रियया गृहे क्वापि धर्मसेवमानमर्थकामौ च कुत्रचित् ध्यायन्तम् एकमासीनं पुरुषं प्रकृतेः परं प्रशोसन्तं गुरून् क्वापि कामैर्भोगैः सपर्यया कुर्वन्तं विग्रहं कैश्चित् सन्धिं चान्यत्र केशवम्
कुत्रापि सह रामेण चिन्तयन्तं सतां शिवं पुत्राणां दुहितॄणां च काले विद्युपयापनं दौरवैरस्तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्थानोपानयनैर्पत्यानां महोत्सवान् वीक्ष्य योगेश्वरेशस्य येषां लोकाभिस्मृते यजन्तं सकलान् देवान् क्वापि क्रतुभिर्ऊर्जितैः पूर्तयन्तं क्वचित् धर्मं कूपाराम मठादिभिः चरन्तं मृग्यां क्वापि हयम् आरुह्य सैन्धवं घ्नतं ततः पशून् मेध्यान् परीतं यदुपुङ्गवैः अव्यक्तलिङ्गं प्रकृतिस्वन्तं पुरगृहादिषु क्वचिचरन्तं योगेशं तदद्भावा बुभुत्सया अथोवाच ऋषिकेशं नारदः प्रसन्निव योगमायोदयं वीक्ष्य मानुषीमीयुषो गतिं विधाम योगमायस्ते दुर्दर्शा अपि मायिनाम् योगेश्वरात्मनिर्भाता भवत्पादनिसेवया अनुजानीहमादेव लोकान्ते यशसा प्लुतान् पर्यटामि तयोद्गायन् लीलां भुवनपावनीं श्रीभगवानुवाच ब्रह्मण्यधर्मस्य वक्ताहं करतां तदनुमोदिता तच्छयल्लोकम् इमम् आश्रिता पुत्रमाखिदा श्रीशुकुवाच इत्याचरन्तं सद्धर्मान् पावनान् ग्रामेधिनां तमेव सर्वगृहेषु सन्तमेकं ददर्शः कृष्णस्यानन्तवीर्यस्य योगमायामहोदयं मुहुर्दृष्ट्वा ऋषिर्भूतो विस्मितो जातकौतुकः इत्यर्थकामधर्मेषु कृष्णेन सिद्धितात्मना सम्यक् सभाजिता प्रीतस्तमेवानुस्मरन् यौ एवं मनुष्यपदवीम् अनुवर्तमानो नारायणोऽखिलभवाय गृहीतशक्तिः रेम्यङ्ग षोडशसहस्रवराङ्गनानां सवीडसौहृदनिरीक्षणय हासजुष्टा यानीय विश्वविलयोद्भववृत्तहेतुकर्माण्यनन्विषयान् हरिश्चकार यस्तङ्गायत् शृणोत्यनुमोदते वा भक्तिर्भवेद् भगवते अपवर्गमार्गे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णगार्हस्थ्यदर्शनं नाम एकोनसप्ततितमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ सप्ततितमोऽध्यायः। श्रीशुकुवाच अथोषस्योपवृत्तायां कुक्कुटान् पूजतो वसपन् गृहीतकण्ठ्या पतिभिर्माधव्यो विरहातुराः पयांस्यरुरुवन् कृष्णं बोधयन्तीव वन्दिनः गायत्स्वलिसीन्द्रियाणि मन्दारवनवायुभिः मुहूर्तं तं वैदर्भीं नामृष्यत तदिशोभनम् परिरम्भणविश्लेषात् प्रियभाव्यन्तरं गता ब्राह्मे मुहूर्तम् उत्थाय वायुरुपस्पृश्य माधवः तद्यौ प्रसन्नकरणम् आत्मानं तमसः परम् एवं संज्योतिरनव्यं व्यक्तम् एकं स्वयं ज्योतिरनन्यव्ययं स्वसंस्थया नित्यनिरस्तकल्मषं स्वशक्तिभिर्लक्षितभावनिवृत्तिम् अथाप्लुतो अम्बस्मले यथा विधि क्रियाकलापं परिधाय वाससि चकार सन्ध्योपगमादिसत्तमो हुतानलो ब्रह्मजजापवाग्यता उपस्थायार्कमुदन्तं तर्पयित्वात्मनः कलाः देवान्निशीन पितॄन् वृद्धान् विप्रानर्भशचात्मन्वान् धेनूनां रुक्मणिशृङ्गीणां साध्वीनां मौक्तिकसृजां पयस्विनीनां गृष्टीनां सद्वत्सानां सुवाससां ददौ रूप्यकुराग्राणां सौमाजिनतिलैसा अलङ्कृतेभ्यो विप्रेभ्यो बध्वं दिने दिने गोविप्रदेवता वृद्धगुरून् भूतानि सर्वसा नमस्कृत्याद्वसम्भूतिर्मङ्गलानि समस्पृशत् आत्मानं भूषयामास नरलोकविभूषणं वासोभिर्भूषणैः स्ववीर्यैर्दिव्यस्त्रगनुलेपनैः
अवेक्ष्याख्यं तदा दर्शं गोविसृद्विजदेवताः कामांस सर्ववर्णानां पौरान्तः पुरचारिणां प्रदाप्रकृतिः कामैः प्रत्योष प्रत्यनन्दत सविभज्याग्रतो विप्रान् स्रक्ताम्बूलानुलेपनैः हृदये प्रकृतिर्दारानुपायुक्तः ततः स्वयं तावत् सूत उपानीय चन्दनं परमाद्भुतं सुग्रीवाद्यैर्युक्तं प्रणम्यावस्थितोऽग्रतः गृहीत्वा पाणिना पाणिसारस्थेस्तमथारुहत् सात्यग्धवसंयुक्ता पूर्वाद्रिविमभास्करा ईक्षितवन्ता पुरस्त्रीणां सव्रीडप्रेमवीक्षितैः कृच्छाद्विस्तृतो नीरगाज्जहातहासो हरन्मनः सुधर्माख्या सभा सर्वे विष्णुभिः परिवारितः प्राविशदजन्निविष्टानां न सन्त्यङ्गषडूर्मया तत्रोपविष्टा परमासने विभुर्बभौ सुभासा ककुभोऽवभासयन् वृतो नृसिंहैर्यदभिर्दयुत्तमो यथोडुराजो दिवितारकागणैः तत्रोपमन्त्रिणो राजन्नानाहास्यरसैर्विभुम् उपतस्थुर्नटाचार्या नर्तक्यताण्डवैः पृथक् मृदङ्गवीणामुरजमेणुतालदरश्वनैः नर्तुर्जगुस्तुष्टुश्चुंसूतमागधवन्दिनः तत्राहुर्ब्राह्मणा केचिदासीना ब्रह्मवादिनः पूर्वेषां पुण्ययशसां राज्ञां चाकथयन् कथाः तैत्रेयकः पुरुषो राजन्नागतो पूर्वदर्शनः विज्ञापितो भगवते प्रीतिहारे प्रवेशितः सा नमस्कृत्य कृष्णाय परेशाय कृताञ्जलिः राज्ञामावेदयद् दुःखं जरासन्धनिरोधजम् ये चादिग्विजये तस्य सन्नतिं न ययुर्नृपाः प्रसह्य रुद्धास्तेनासन्नयुते द्वे गिरिव्रज कृष्ण कृष्णा प्रमेयात्मन् प्रपन्न भयभञ्जन वयं त्वां शरणं यामो भवभीता पृथग् धियः लोको विकर्मनिरता कुशले प्रमत्तः कर्मण्डयं त्वदिते भवदर्शने स्वे यस्तावदस्य बलवानिः जीवितासां सद्यस्य छिन्नत्यनिमिषाय नमोऽस्तु तस्मै लोके भवान् जगदिनं कलयावतीर्णः सद्रक्षणाय खलनिग्रहणाय चान्यः कश्चित् त्वदीयमतियाति निदेशमीशं किं वा जनाः सुकृतिं रक्षति तन्यविद्मः स्वप्नायितं नृपसुखं परतन्त्रमीश सद्भयेन मृतकेन धुरं वहामः हित्वा तदात्मनि सुखं त्वदनीह लभ्यं क्लिश्यामहे अतिकृपणास्तव माययेह तन्नो भवान् प्रणतशोकहराङ्घ्रियुग्मो बन्धान् वियुङ्क्षमगधाह्य कर्मपाशात् यो भूभुजो युतमतङ्गजवीर्यमेको बिभ्रदरुदोरुरोधभवने मृगराडिवावीः यो वै त्वया दिनमकृत्य उदात्तचक्रभग्नो मृधे खलु भवनन्तमनन्तवीर्यं जित्वा नृलोकनिरतं सकृदूढदर्पो युष्मत्प्रजारुजति नो जित तद्विधेहि तुतुवाच इति मागधसंरुद्धा भवदर्शनकाङ्क्षिणा प्रपन्ना पादमूलं ते दीनानां संविधीयतां श्रीशुकुवाच राजदूते ब्रुवत्वेयं देवर्षि परमद्युतिः बिभ्रति पिङ्गजटाभारं प्रादुरासीद यथा रविः तं दृष्ट्वा भगवान् कृष्णः सर्वलोकेश्वरेश्वरः भवन्त उत्थितः श्रीकृष्णः ससभ्यासानुगो मुदा सभाजयित्वा विधिवत् कृतासनपरिग्रहं बभासे सून्नृतैर्वाक्यै श्रद्ध्या तर्पयन् मुनिम् अपि सुध्यति लोकानां त्रयाणां कुतो भयं ननु भूयान् भगवतो लोकान् पर्यटतो गुणः
नहि ते अवितं किंचिन लोकेष्वि नहि ते अवितं किंचिन नहीं ते अवितं किंचिन लोकेऽसीश्वरकर्तृषु अहं पृच्छामहे युष्मान् पाण्डवानां चिकीर्षितम्। श्रीनारदुवाच दृष्ट्वा मया ते बहुशो दुरत्यया माया विभो विशुश्रसस्य मायिनः भूतेषु भूम शरतासु शक्तिभिर्वर्णैरिवच्छन्नरुचो न मेऽद्भुतं तवेहितं को हरति साधु वेदितुं समाययेदं सृजतो नियक्षतः यद् विद्यमानात्मतयावभासते तस्मै नमस्ते स्वविलक्षणात्मने जीवस्य या संसरतो विमोक्षणं न जानतोऽनर्थवाक्शरीरितः लीलावतारै स्वयसः प्रदीपकं प्राज्वालयत्वा तमहं प्रपद्ये अथाप्यास्राववे ब्रह्म नरलोकविडम्बनं राज्ञा पैतृष्वसेयस्य भक्तस्य चकीर्षितम् यच्छति त्वां मखेन्द्रेण राजसूयेन पाण्डवः पारमेष्ठ्यकामो नृपतिस्तद्भवाननु मोदतां तस्मिन् देव क्रतुवरे भवन्तं वै सुरादयः दिदृक्षवा समेष्यन्ति राजानस्य यशस्विनः श्रवणात् कीर्तनाध्यानात् पूजयन्ते वा श्रवणात् कीर्तनाध्यानात् पूयन्ते वसायिनः तव ब्रह्ममयस्येष किमुतेक्षाभिमर्शिनः यस्यामलं दिवीयसा प्रथितं रसायां भूमौ चाति भुवनमङ्गलदिग्वतानां तानं मन्दाकिनीति विभोगवतीति चाधो गङ्गेति चेह चरणाम्बु पुनाति विश्वं श्रीशुकवाच तत्र ते स्वात्मपक्षे स्वगृह्णत्सु विजिगीषया वाचः पेशैस्मयन् भृत्यम् उद्भवं प्राह केशवः श्रीभगवानुवाच त्वं हि न परमं चक्षु श्रुवन्मन्त्रार्थतत्त्ववित् तत्रार्थब्रूह्यनुष्ठेयं श्रद्धं करवाम तत् इत्युपामन्त्रितो भरता सर्वज्ञेनापि मुग्धवत् निदेशं शिरसाधाय उद्भवा प्रत्यभासत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे भगवद्ध्यानविचारे सप्ततितमोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय, उमापति महादेव जी की जय, पवन सुत हनुमान जी की जय। जय जय श्री सीताराम।